नमो नमः। तर्हि अद्य त्रयोदश अध्यायस्य प्रारम्भं कुर्मः। एतावत् गीतायां प्रथमतः अन्तपर्यन्तम् एकः एव विषयः अस्ति। तत्र इदानीं षडाध्यायी षडाध्यायी समाप्ता, द्वितीया षडाध्यायी समाप्ता, इदानीं तृतीया षडाध्यायी तस्य प्रारम्भं कुर्मः। तत्र जनाः वदन्ति यथा प्रथमेषु षट्सु श्लोकेषु तत् कर्मयोगविषये उक्तमस्ति। अनन्तरं द्वितीये षट्सु द्वितीये षट्सु श्लोकेषु तत्र भक्तियोगः उक्तः अस्ति। अनन्तरं तृतीये सत्रे षट्सु श्लोकेषु तत्र ज्ञानविषये ज्ञानयोगः उक्तः अस्ति। एतत् जनाः वदन्ति, किन्तु तद् न योग्यम्, अयोग्यमेव। तत्र तादृशं वाटर् टैट् कम्पार्ट्मेण्ट् न कृतमस्ति भगवता। तत्र किमस्ति, प्रथमतः अन्तपर्यन्तं गीतायाम् एकः एव विषयः अस्ति। कः विषयः? भगवान् किं वक्तुमिच्छति? कर्मयोगः आचरणीयः। कर्मयोगस्य विषये एव गीता उक्ता अस्ति। कथं ज्ञातुं शक्नुमः किमर्थं गीता उक्ता? तत्र पश्यामः, तर्कशुद्धमस्ति एतत्। अधिकं तत्र चिन्तनस्य आवश्यकता एव नास्ति। केवलम् उद्देशः कः अस्ति? गीतायाः उद्देशः कः? उद्दिष्टं किं? किमर्थं गीता उक्ता? तर्हि प्रथमे अध्याये तत् सर्वम् उक्तमस्ति। अर्जुनस्य सम्भ्रमः यः आसीत् तदर्थमेव गीता उक्ता आसीत्। सम्भ्रमः कः? मया एतत् कर्म करणीयं वा न करणीयं? तत्र युद्धस्य इव घोरकर्म मया करणीयं वा न करणीयम् इति प्रश्नः अस्ति। इत्युक्ते कर्म करणीयं वा न करणीयं, तदर्थमेव भगवान् सर्वं वदति। तस्य परिणामः कः वयं द्रष्टुं शक्नुमः। अर्जुनेन किं कृतं? यदि भगवान् केवलं ज्ञानम् एव वक्तुम् इच्छति वा केवलं भक्तिं वक्तुम् इच्छति, तर्हि अर्जुनः तस्य परिणामं वयं द्रष्टुं शक्नुमः। किं भवेत् परिणामः? कः परिणामः अभविष्यत्? तत्र अर्जुनेन सर्वं त्यक्त्वा ज्ञानप्राप्त्यर्थं वनं गत्वा सन्यासं स्वीकृत्य सः अगमिष्यत्। वा किम् अभवत्? अभविष्यत् केवलं मन्दिरं प्रति गत्वा भजनं कीर्तनं कृत्वा भक्तिं प्रति गत्वा तत्र एव सर्वम् अकरिष्यत्। किन्तु परिणामं वयं किं पश्यामः? तत्र अर्जुनेन युद्धं कृतम्। इत्युक्ते युद्धम् एतत् एकं कर्म। तत्र अर्जुनस्य कृते तत् कर्म नियतं कर्म आसीत्। अर्जुनस्य धर्मः क्षत्रियधर्मः। क्षत्रियस्य कृते धर्मस्य रक्षणम् इति एकमेव नियतं कर्म अस्ति। तत् कर्म अर्जुनेन करणीयमेव इति भगवान् उक्तवान् आणि अर्जुनेन तत् कृतम्। तर्हि परिणामं यदि वयं पश्यामः, उद्दिष्टं पश्यामः, परिणामं पश्यामः, चेत् वयं ज्ञातुं स्पष्टतया शक्नुमः कि तत्र कर्मयोगस्य विषये एव उक्तमस्ति। तर्हि अन्ये विषयाः किमर्थम् आगताः? तस्य विषये चिन्तनं कुर्मः। तर्हि कर्मयोगः इत्युक्ते किं? कर्मयोगः इत्युक्ते तत्र मम कृते भगवता दत्तं यत् नियतं कर्म अस्ति, तत् कर्म मया फलाशां त्यक्त्वा भगवते समर्प्य करणीयमेव इति अस्ति कर्मयोगः। फलाशां त्यक्त्वा, कर्म त्यक्त्वा न, फलाशां त्यक्त्वा कर्म करणीयम्। एतदपि किमर्थमस्ति? प्रश्नः किमर्थम् आगतः? यदि वयं तत्र मोक्षप्राप्तिः आवश्यकी अस्ति। मोक्ष यदा भवति तदा तद् यत् पुरुषः अस्ति, अस्माकं यः क्षेत्रज्ञः अस्ति, तस्य मेलनं यदा भवति पूर्णतया, तर्हि तेन किं भवति? पुनः पुनः पुनर्जन्म न भवति। पुनर्जन्म कदा भवति? तर्हि
गमनागमनं भवति। मृत्यु पुनः वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नूतनं शरीरस्य प्राप्तिः, नूतनस्य शरीरस्य प्राप्तिः पुनः पुनः भवति। एकं जन्म त्यक्त्वा मृत्यु भूत्वा पुनः नूतनं जन्म प्राप्नोति। तत्र मुक्ति न भवति। किमर्थं न भवति? तत्र कर्मबन्धनम् अस्ति। कर्मबन्धनं किं करोति? यत् यत् कर्म एतस्मिन् जन्मनि क्रियते तस्य बन्धनं भवति। यदि उत्तमं कर्म क्रियते तर्हि उत्तमा गति, उत्तम जन्म प्राप्यते, उत्तमं जन्म प्राप्यते। यदि पापकर्म कुर्मः तर्हि पुनः नरकं प्रति गत्वा तादृशं जन्म प्राप्यते। तर्हि मोक्षप्राप्तिः न भवति। अतः अर्जुनस्य यः प्रश्नः तदर्थमेव अस्ति, मोक्षप्राप्त्यर्थम् एतद् अवरोधं भवेत् वा न भवेत्। प्रथमं तु मम धर्मः अस्ति इति तु योग्यं। भगवान् उक्तवान् नियतं कर्म करणीयं, योग्यं नियतं कर्म अस्ति। अर्जुनस्य कृते नियतं कर्म क्षत्रियधर्मः, ततः धर्मस्य रक्षणं धर्मे युद्धं करणीयं। यथा मोदी महोदयस्य कृते नियतं कर्म भगवता दत्तमासीत्, महोदयेन तत् कृतं। तर्हि तादृशं युद्धं करणीयम् इति भगवतः कथनम् आसीत्। एतत्तु योग्यं, किन्तु तेन कर्मणः बन्धनं तु भवेत् वा न भवेत् इति अर्जुनस्य प्रश्नः। कर्मबन्धनं यदा भवति तर्हि पुनः मोक्षप्राप्तिः न भवति, पुनः पुनर्जन्म भवति एव। अतः कर्मणः अकर्म कथं भवेत्, येन तस्य बन्धनं न भवेत् इति विषये भगवान् सर्वं वदति। तर्हि कर्मयोगः यदि आचरामः तर्हि तेन कर्मणः बन्धनं न भवति। कर्म कृत्वा अपि तत् कर्म अकर्म कथं भवति इति विषये सर्वं गीतायाम् उक्तमस्ति। प्रथमं तु नियतं कर्म करणीयमेव, केवलं कर्म न करणीयं, कर्मयोगः आचरणीयः। इत्युक्ते यद् नियतं कर्म मम कृते भगवता दत्तमस्ति तत् कर्म मया भगवते समर्प्य फलाशां त्यक्त्वा फलत्यागं कृत्वा करणीयमेव इति अस्ति कर्मयोगः। सः कर्मयोगः आचरणीयः एव। तर्हि कर्मयोगः आचरणीयः यदा भगवान् वदति तदा पुनः तत्र किम् आगच्छति? कर्मयोगे तत्र भगवते समर्प्य इति प्रश्नः आगच्छति। तर्हि भगवते समर्प्य इत्युक्ते भगवान् इत्युक्ते कः? भगवान् इत्युक्ते कः, किम् इति प्रश्नः आगच्छति। अतः भगवतः यथार्थस्वरूपम् आवश्यकमस्ति। यदि कोऽपि मां वदेत् कि एतत्तु अमुक जनाय एतत् दातव्यं, एतत् एषा लेखनी अस्ति, एषा लेखनी दातव्या कस्मैचित् जनाय, किन्तु यदि अहं न जानामि कः जनः सः इति तर्हि कथम् एतत् शक्यमस्ति मम कृते? कस्मै दातव्यं तस्य नाम संकेतः आवश्यकः। अन्यथा केवलं कोऽपि आगत्य मां वदेत् एषा लेखनी कस्मैचित् एतत् दातव्या, तर्हि कस्मैचित् इत्युक्ते कस्मै इत्युक्ते कः, कस्मै दातव्या? तस्य नाम रूपं वा किमपि तु संकेतः एतत्तु आवश्यकः। तथैव यदि भगवते समर्प्य यदि वदामः तर्हि भगवान् कः, तस्य यथार्थ स्वरूपं किम् इति आवश्यकं भवति। अतः तस्य यत् ज्ञानमस्ति तत् ज्ञानं, तर्हि तदर्थं ज्ञानयोगः अपि आगतः। तर्हि भगवतः स्वरूपं किं, सा यथार्थ स्वरूपं किं, तत्र तस्य विस्तारः कथम् अभवत्, एकमेव ब्रह्मतत्त्वम् आसीत् तस्य विस्तारः कथम् अभवत् इति सर्वं यद् अस्ति तद् ज्ञानविज्ञानम् आगच्छति। अतः विषयः आगतः, यस्य प्रारम्भः सप्तमे अध्याये अभवत्। तर्हि प्रथमेषु श्लोकेषु प्रथमतः अन्तपर्यन्तं कर्मयोगः एव उक्तः अस्ति। प्रथमं कर्म करणीयम् इति विषये तृतीये चतुर्थे अध्याये कर्म करणीयं, पुनः कथं करणीयम् इति विषये तृतीये चतुर्थे अध्याये आगच्छति। तदर्थं बुद्धिः समा करणीया अस्ति, युक्ता करणीया अस्ति।
तर्हि तदर्थं बुद्धेः स्थिरता आवश्यकी, तदर्थं मनसः स्थिरता आवश्यकी। मनः तु चञ्चलं, तर्हि कथं करणीयं? तदर्थम् उपायः सूचितः। तदर्थं पतञ्जलियोगस्य 6 अध्याये तदागच्छति। तर्हि एतत् कथं करणीयं, ध्यानधारणा कथं करणीया, पतञ्जलियोगशास्त्रं यदस्ति तस्य उपयोगमपि कृत्वा कथं करणीयम्। अतः तत्र पतञ्जलियोगस्य विषये अपि 6 अध्याये वर्णनम् आगच्छति। अनन्तरं 7 अध्यायतः ज्ञानविज्ञानविषये भगवान् वदति। ज्ञानविज्ञान इत्युक्ते भगवतः मूलं स्वरूपं किं, यथार्थस्वरूपं किं, भगवान् इत्युक्ते कः? भगवान् इत्युक्ते तद् ब्रह्मतत्त्वं, तत् पुरुषः, प्रकृति, तत्र तस्य वर्णनं भगवान् आदौ करोति 7मे अध्याये तथा 8मे अध्याये। किञ्चित् संक्षेपेण करोति, विस्तरेण न करोति, अतः सम्भ्रमः वर्धते। भगवान् तत्र स्पष्टीकरोति कति तत्त्वानि सन्ति, 25 तत्त्वानि सन्ति। तेन एव एतत् सृष्टेः निर्माणम् अभवत्। तत्र प्रथमं तु पंचमहाभूतानि, तर्हि आकाश, वायु, अग्नि, जलं, पृथ्वी, एते 5 तत्त्वानि सन्ति। तेषां मिश्रणेन सर्वं जगतः, सर्वस्य जगतः निर्माणं भवति। किन्तु तत्र चेतना नास्ति, केवलं पंचमहाभूतानि सन्ति। तत्र 5 तन्मात्रा सन्ति, 5 विषयाः सन्ति। अतः तत् पुनः तत्त्वानि, पुनः तेषां ज्ञानं भवेत्, अतः ज्ञानेन्द्रियाणि भवन्ति, पुनः कर्मेन्द्रियाणि अपि भवन्ति। तर्हि 5 कर्मेन्द्रियाणि, 5 ज्ञानेन्द्रियाणि, 5 तन्मात्रा तथा 5 महाभूतानि इति मिलित्वा 20 तत्त्वानि भवन्ति। 20 तत्त्वानि पुनः तत्र मनः, बुद्धि, अहङ्कारः इति आगच्छन्ति। तत्रैव 20। तत् कुतः आगच्छन्ति? प्रकृत्याः आगच्छन्ति। अतः प्रकृतिः इति एकं तत्त्वं, पुरुषात् एव प्रकृतिः आगच्छति। अतः पुरुषः इति 25तमं तत्त्वं। तादृशं 25 तत्त्वानि सन्ति। एतदस्ति भगवतः स्वरूपं। तत्र पुरुषः इत्युक्ते उपरि यदस्ति ब्रह्मतत्त्वं, तद् अव्ययम्, अक्षरम्, अचिन्त्यम्, एतत् सर्वं यदस्ति तद् ब्रह्मतत्त्वम् एकमेव अस्ति। ततः एव प्रकृतिः आगच्छति। प्रकृतिः त्रिगुणात्मका अस्ति। अतः प्रकृतिः सर्वं करोति, अनन्तरं विस्तारं प्रकृतिः करोति। एकमेव अस्ति, तस्य बहु विविधता कथम् आगच्छति? एकस्मिन्नेव ब्रह्मतत्त्वे विविधता मायया आगच्छति। का अस्ति या माया? सा एव प्रकृतिः। तर्हि प्रकृतिः त्रिगुणात्मका अस्ति। तत्र सत्त्वरजतम इति गुणत्रयमस्ति। तर्हि गुणत्रयस्य मिश्रणेन तत्र विविधता दृश्यते। यथा वयं पश्यामः, वर्णाः, कति वर्णाः सन्ति? बहवः वर्णाः सन्ति, किन्तु मूलवर्णाः कति? 3 एव, रक्तवर्णः, हरितवर्णः, पीतवर्णः। तेषां मिश्रणेन एव सृष्टेः निर्माणं भवति। सर्वस्याः सृष्टेः निर्माणम् एतेषां मिश्रणेन एव भवति। तथैव तर्हि बहवः रङ्गछटाः वयं द्रष्टुं शक्नुमः। तथैव प्रकृतेः अपि केवलं त्रिगुणाः एव सन्ति। तर्हि त्रिगुणानां गुणत्रयाणां मिश्रणेन एव एतत् विविधता सर्वत्र दृश्यते। सत्त्वरजतम, कस्य गुणस्य आधिक्यं? सत्त्वस्य आधिक्यं वा किं वा प्रमाणं? पूर्णतया सत्त्विकं किमपि नास्ति, पूर्णतया तामसिकमपि किमपि नास्ति, प्रमाणमस्ति। आधिक्यं, कस्य आधिक्यम् अस्ति, तेन विविधता दृश्यते इति। एतत् सर्वम् अस्ति। तत् अपरा प्रकृतिमध्ये अस्ति। परा प्रकृति इत्युक्ते परब्रह्म, परमेश्वरः इति। एतत् प्रथमं भगवान् क्षर तथा अक्षर सृष्टि विषये वदति। एतद् या अस्माकं पुरतः दृश्यमाना या सृष्टिः अस्ति, सा सृष्टि अपरा प्रकृति मध्ये अस्ति। तत्र सर्वं
एतत् फिजिक्स् केमिस्ट्री बायोलॉजी आदि शास्त्राणि सन्ति। मेडिकल शास्त्रम्, अनाटॉमी, फिजियोलॉजी, बायोकेमिस्ट्री, एतानि सर्वाणि शास्त्राणि यानि सन्ति तानि अपरा प्रकृतिमध्ये सन्ति। तत् अस्ति विज्ञानम्। किन्तु तस्य परे, तस्याः परे परा प्रकृति अस्ति, तदेव परब्रह्म, ब्रह्मतत्त्वम्। एतत् सर्वं ज्ञान विज्ञान विषये सप्तमे अध्याये उक्त्वा अष्टमे अध्याये अपि अधिकम् उक्त्वा तत्र सर्वत्रामेव अस्मि, अधिदेवः, अधिभूतः, अधिदैवः इति सर्वम् अहमेव इति सर्वम् अष्टमे अध्याये उक्त्वा एतत् ज्ञानं यदस्ति अतः ज्ञान विषयः अत्र आगतः। तर्हि प्रथमं कर्म विषये कर्मयोगः एव करणीयः इति प्रारम्भं कृत्वा तस्य कृते भगवतः स्वरूपं ज्ञापयितुं ज्ञानमार्गस्य विषये ज्ञानस्य विषये विज्ञानस्य विषये भगवान् उक्तवान्। केवलं तत्र समाप्तं न अभवत्, तत्र प्रारम्भः जातः। किन्तु किमस्ति तत्र पुनः एतत्तु सर्वं बुद्धिगम्य अस्ति। तर्हि एतेन मार्गेण ज्ञानमार्गेण यदि गच्छामः, भगवतः स्वरूपं जानीमः, तेन एव कर्म कर्तुं भगवते समर्प्य एतत् सर्वं यदि वयं कर्तुं शक्नुमः, तथापि तत् भगवतः स्वरूपं ज्ञातुं बहु क्लेशाय अस्ति। किमर्थं? तस्य वर्णनमेव न शक्यमस्ति, तथा अचिन्त्यमस्ति। अतः सामान्यजनानां कृते कोऽपि भिन्नः मार्गः आवश्यकः। अतः यस्य पूजनं करणीयं तस्य स्वरूपमेव अस्माकं पुरतः न भवति, तर्हि कथं करणीयम्? अतः सगुणरूपेण पुनः भगवान् दर्शयति। एतस्य एव निर्गुणरूपस्य एव निर्गुण निराकार इति सत्यमस्ति, किन्तु तस्य एव सगुणरूपं यदि वयम् अस्माकं दृष्टेः पुरतः स्थापयामः प्रतीकरूपेण, तर्हि तस्य भक्तिः शक्यमस्ति, सुलभमस्ति। अतः भक्तिविषये तत्र आगतः। पुनः किमस्ति? एतत् सर्वं बुद्धिगम्य, अहं तु द्रष्टुं न शक्नोमि। यदि कोऽपि शास्त्रज्ञः किं वदति, मया यद् दृष्टमस्ति तदेव सत्यं, मया वा अन्येन केनचित् यद् दृष्टमस्ति, यत् सिद्धं कृतमस्ति, प्रमीतमस्ति, यस्य प्रमेयः अस्ति, सिद्धता अस्ति, तदेव सत्यम् इति शास्त्रज्ञाः वदन्ति। किन्तु तत् शक्यं नास्ति। अत्र कथं द्रष्टुं शक्नुमः? तर्हि तत्र विश्वासः अपि आवश्यकः अस्ति, श्रद्धा आवश्यकी अस्ति। यदा माता वदति भवान् मम पुत्रः, तर्हि पुत्रः स्वीकरोति साक्षात्। किं तदा न वदति कथम् एतत् सिद्धं करोतु, सिद्ध कर भवती मम माता कथमस्ति, तर्हि तत्र जेनेटिक् स्टडी कृत्वा एव सिद्धं करोतु इति न वदति, विश्वासं करोति, श्रद्धां करोति। तथैव श्रद्धा अपि आवश्यकी अस्ति। भक्ति तस्य नाम एव भक्तिः। तर्हि भक्तिः आवश्यकी अस्ति, अन्यथा एतत् केवलं ज्ञानं न शक्यम्। अतः भक्तिविषयः अपि आगतः। किन्तु केवलं भक्ति इति अपि न, पुनः किं करणीयं? कर्मयोगः आचरणीयः। अतः प्रथमेषु षट्सु श्लोकेषु, पञ्चषु वा षट्सु श्लोकेषु कर्मयोगस्य विषये अधिकम् उक्त्वा, पूर्णं केवलं न, पुनः तस्य एव स्पुष्टीकरणार्थं सप्तमे अध्याये प्रारम्भं करोति ज्ञानविज्ञानविषये उक्तं। सः एव विषयः अन्तपर्यन्तं गच्छति, मध्ये एव भक्ति अपि आगच्छति। नवमे, दशमे, एकादशे अध्याये पुनः केवलं भक्ति एव विषयः नास्ति। तत्रापि भक्त्या एतत् करणीयम् इति केवलम् उक्तमस्ति। अतः भक्ति एव तत्र एकः अन्यः विषयः आगतः। मूलविषयः अस्ति कर्मयोगः। तर्हि तत्र पुनः सप्तमे अध्याये यस्य प्रारम्भः जातः, मध्ये किञ्चित् खण्डितः जातः। केवलं भक्तिविषयः आगतः, अतः मध्ये खण्डितः जातः। तत्र दशमे अध्याये, एकादशे अध्याये तस्य सगुणरूपस्य वर्णनं कृतमस्ति। सगुणरूपं कथम् अस्ति इति विषये। पुनः एकादशे अध्याये भगवान् वदति एतत् सर्वं केवलं बुद्धिगम्य अस्ति। पुनः
एतद् यद् मम स्वरूपमस्ति तत् ज्ञातुम् अशक्यमेव। तप तपसः अपि अशक्यं, तपसा अपि अशक्यं, ज्ञानेनापि अशक्यं, सर्वं तत्र अशक्यमेव। तदर्थं तस्य कृते केवलं भक्ति आवश्यकी, श्रद्धा आवश्यकी। एतत् सर्वम् उक्त्वा अतः केवलं मम यः अनन्यः भक्तः अस्ति सः एव मम एतत् स्वरूपं द्रष्टुं शक्नोति। द्रष्टुम् इत्युक्ते साक्षात् द्रष्टुं न, ज्ञातुं शक्नोति इति भगवान् 11 अध्याये वदति। पुनः 12 अध्याये प्रश्नः आगच्छति, यदि भगवान् आदौ तु उक्तवान् निर्गुण भक्तः, निर्गुण मम निर्गुणं स्वरूपमेव योग्यं स्वरूपमस्ति, एतत्तु प्रतीकरूपेण सगुणरूपमस्ति, तर्हि कस्य उपासना करणीया? ये जनाः अव्यक्तस्य उपासनां कुर्वन्ति ते श्रेष्ठः वा ये सगुणरूपस्य मन्दिरं प्रति गत्वा मूर्तिपूजां कुर्वन्ति ते श्रेष्ठः इति कथनमस्ति। तर्हि भगवान् तदा वदति एतत् मार्गद्वयम् अस्ति चेदपि एकेन मार्गेण तत्रापि मोक्षप्राप्ति भवति एव, ज्ञानप्राप्ति। यः कोऽपि कदापि मन्दिरं प्रति न गच्छति, मूर्तिपूजां न करोति, किमपि न करोति, किन्तु मम निर्गुण यत् ब्रह्मतत्त्वमस्ति तस्य विषये ज्ञानेन चिन्तनं कृत्वा तस्यैव चिन्तनं नित्यं करोति, तेन एव एकरूपतां प्राप्नोति, सः अपि मोक्षं प्रति गन्तुं शक्नोति, तस्य कृते अपि मोक्षप्राप्तिः भवति एव। किन्तु सः मार्गः कष्टदायकः अस्ति, क्लेशाय अस्ति, कण्टक पूर्णः अस्ति। अतः तस्य अपेक्षया एता मार्गः सुलभः मार्गः सर्वेषां जनानां कृते अस्ति, अतः भक्तिमार्गः श्रेष्ठः। एतत् सर्वं करणीयम्। अत्र अवधानं नास्ति, मम कथनं किमस्ति, अत्र अवधानं नास्ति, गृहे एव सर्वमस्ति, तत्र एव अवधानं। निशा भगिनी, निशा कुलकर्णी। अस्तु, तर्हि एतत् सर्वं यदि एषा विषयः बहु गभीरः, अत्र अवधानं केवलं जाता जाता बघू म्हटलं ते आधी घरातलं बघू, सगळं बघू, इकडे तिकडे बघू, इतर सगळे विषय बघू, न शक्यम्, अशक्यं। विषयः बहु गभीरः, अतः अत्र पूर्णम् अवधानं भवेत्। मनः, भगवान् एव, अर्जुन एव वदति, मनः चञ्चलम् अस्ति, अत्र तत्र भ्रमणं करोति, किन्तु अभ्यासेन शक्यम् अस्ति। तस्य वायो इव दुर्निग्रहः अस्ति, किन्तु तस्यापि नियन्त्रणं शक्यमस्ति। तत् करणीयमेव, प्रयत्नेन करणीयं, तेन एव विषयः। अन्यथा अत्र उपस्थातुं तत्र समयस्य व्ययः एव, अन्यत् किमपि नास्ति। पूर्णतया अत्र अवधानं भवेदेव। अस्तु, तर्हि एतत् तस्य कृते मध्ये मध्ये एतत् सर्वं उक्त्वा पुनः 13 अध्याये पुनः ज्ञानस्य विषये आगतः। मध्ये एव केवलं बुद्धिगम्यं यत् सर्वमस्ति तदर्थं भक्त्या एतत् सर्वं करणीयं, श्रद्धया एतत् करणीयं, विश्वासेन एतत् करणीयं। श्रद्धा भक्ति इत्युक्ते न केवलं, पुनः पुनः वदामि, भक्ति इत्युक्ते, भक्तिमार्गः इत्युक्ते न केवलं मन्दिरं प्रति गत्वा आदिनं पूजामर्चनां करणीयम् इति न, तदेव अस्ति एव, किन्तु तदेव नास्ति। मन्दिरं गत्वा भजनं कुर्वन्ति, किन्तु मनः तु अन्यत्र अस्ति। मम कृते किं किम् आवश्यकं, मम विषये के किं वदन्ति, तत्र यदि मनः अस्ति तर्हि मन्दिरम् आदिनम् उपविश्य अपि तत्र कोऽपि लाभः न भवति। तत्र आदिनं के वदामि, नव भक्तिः, तर्हि 9 प्रकाराः सन्ति भक्त्याः, ते सर्वे तेन मार्गेण सर्वं कुर्वन्ति, किन्तु मनः स्थिरः नास्ति। मनः तर्हि व्यक्तिः तु तत्र कीर्तने अस्ति, कीर्तनं शृणोति, किन्तु मनः तु बहिः अस्ति, अन्यत्र अस्ति। तादृशं न भवेत्। मनः चित्तं मत्कर्म करोतु, मयि मत्परः भवतु इति। मत्परः इत्युक्ते भगवतः,
भगवतः परे यदा भवति तदेव आवश्यकमस्ति। ता एव भक्तिः। भक्ति केवलं बाह्यस्वरूपं न, कर्मणा बाह्यस्वरूपं किं दृश्यते, ते अरे प्रतिदिनं पञ्चवादने उत्थाय मन्दिरं गच्छति, तत्र होराद्वयं होरात्रयं तत्र श्लोकपठनं करोति, स्तोत्रपठनं करोति, सर्वं करोति, अनन्तरं व्रतवैकल्यं सर्वं करोति, तत् क्रियाविशेषबहुलं सर्वं करोति प्रतिदिनं, किन्तु आदिनं मनः तु अत्र तत्र भवति। मनः तु भगवती नास्ति तत्र केवलं बाह्यस्वरूपं तम् अस्ति, किन्तु कर्मणा बाह्यस्वरूपस्य कर्मणा पृष्ठताया बुद्धिः अस्ति। सा बुद्धिः कथम् अस्ति, सा कथम् अस्ति, तदेव महत्त्वपूर्णमस्ति। अन्यथा बुद्धेः चिन्तनम् अन्यत्र गच्छति। कस्यचित् यथा हततायिनः कुर्वन्ति, ते अपि तेषामपि तपः तु अस्ति एव, ते अपि तपः कुर्वन्ति, तेषामपि श्रद्धा अस्ति। ते वदति अल्लाह यः अस्ति तस्य एव एतत् कार्यमस्ति, एतेषां हत्या इति तस्य एव कार्यं, तेषामपि भक्तिः अस्ति, अल्लाह उपरि तेषामपि भक्तिः अस्ति, ते अपि तपः कुर्वन्ति, तत् तेषामपि आयुष्यं सुलभं नास्ति, तत्रापि कष्टाः भवन्ति, तपः अपि अस्ति, तत्रापि तपः, तत्रापि श्रद्धा, तत्रापि सर्वम् अस्ति किन्तु ते किं कुर्वन्ति, हत्याः कुर्वन्ति। तर्हि सापि श्रद्धा, सा तामसी श्रद्धा, तदपि कर्म तामसी कर्म, तदपि तपः तामसी तपः, सः अपि यज्ञः तामसी यज्ञः, एतत् सर्वं तत्र तामसी अस्ति। तथा एतत् सर्वं केवलं कर्मणा बाह्यस्वरूपं न महत्त्वपूर्णं, तत्र बुद्धिः अपि महत्त्वपूर्णम्। अतः भक्ति इत्युक्ते न केवलं मन्दिरं प्रति गत्वा सर्वम् आदिनं तत्र उपविश्य भजनं कीर्तनम् इति केवलं भक्तिः नास्ति, तदस्ति। तर्हि प्रथमः मार्गः अस्ति, प्रथमसोपानः अस्ति, एतत् सर्वं करणीयं, तेन बुद्धेः स्थिरता भवेत्, बुद्धिः सम भवेत्, भगवता सह युक्ता भवेत्, तदर्थम् एषः मार्गः एव। तत् साध्यं नास्ति, तत् साधनमस्ति। एतत् सर्वं साधनं, न तु साध्यं। साध्यमस्ति बुद्धेः समता, स्थिरता, भगवता सह योगः इति अस्ति साध्यं। तदर्थम् एतानि सर्वाणि साधनानि। तर्हि एतत् महत्त्वपूर्णमस्ति। अतः सर्वं एतत् उक्त्वा प्रथमं ज्ञानं विज्ञानविशेषं, तर्हि ज्ञानमूलकं पुनः भक्ति आवश्यकी तु अस्ति, भक्तिमूलकं कर्मयोगः आचरणीयः इति एव विषयः, अतः तु अन्तपर्यन्तम् अस्ति। तदर्थं प्रथमं कर्मविषये उक्त्वा अनन्तरं भगवते समर्प्य इति अर्थः अस्ति। अतः भगवान् कः इति विषये वक्तुं तत्र ज्ञानविज्ञानविषयः आगतः। तस्य प्रारम्भः षष्ठे सप्तमे अध्याये जातः, अन्तपर्यन्तं गच्छति, सप्तम अध्यायपर्यन्तं गच्छति। ज्ञानविज्ञान इत्युक्ते ब्रह्मतत्त्वं किं, तेन सृष्टेः विस्तारं कथम् अभवत् इति विषये पुनः एतत् सर्वं सप्तमे अध्याये क्षराक्षर चर अचर इति सृष्टेः विषये उक्तमस्ति। क्षर अक्षर, यानी अक्षर इत्युक्ते यत् नष्टं भवति, पुनः क्षर इत्युक्ते यत् नष्टं न भवति, तद् मूलतत्त्वम् अक्षर, तस्य विस्तारः अक्षर। एतत् सृष्टेः विषये यथा वयं सृष्टिमध्ये पश्यामः, कमपि वस्तुं यदि वयं स्वीकुर्मः, तस्य यदि विच्छेदनं कुर्मः, स्मॉलेस्ट पार्टिकल ऑफ द matter having all the properties of that matter is called as molecule. Molecule यदि ब्रेक कुर्मः किं भवति, एटम्स। एटम यदि ब्रेक कुर्मः तर्हि अन्ततो गत्वा इलेक्ट्रॉन प्रोटॉन न्यूट्रॉन। मृत्तिकायाः अपि अन्ते इलेक्ट्रॉन प्रोटॉन न्यूट्रॉन, सुवर्णस्य अपि अन्ते इलेक्ट्रॉन प्रोटॉन न्यूट्रॉन। कमपि वस्तुं स्वीकरोतु, अन्ते गत्वा इलेक्ट्रॉन प्रोटॉन न्यूट्रॉन, फिनिश। तर्हि तद् यत् अस्ति एकत्वं,
विविधेषु एकत्वम् इति विषयः तत्र सृष्टेः विषये अस्ति। तद् अक्षर अक्षर इति क्षराक्षर विचारः तत्र जातः। पुनः इदानीं प्रश्नः आगच्छति, शरीरेषु अपि भिन्नता दृश्यते, प्रत्येकं शरीरं भिन्नम्। पिण्डे पिण्डे मति भिन्नः। वयं द्रष्टुं शक्नुमः, विविधतां द्रष्टुं शक्नुमः। यत्र नरेन्द्र मोदी महोदय अस्ति, योगी आदित्यनाथ महोदय अस्ति, शाह महोदय अस्ति, तत्र एव राहुल गांधी अपि अस्ति, तत्र अपि अन्ये अपि जनाः सन्ति, संजय राउतः अपि अस्ति, सर्वे वा तत्र पाकिस्तानी जनाः अपि सन्ति। तर्हि तत्र विविधता दृश्यते, किन्तु तत्रापि एकत्वम् अस्ति एव। तर्हि शरीराणि भिन्नानि, केवलं शरीराणि भिन्नानि, किन्तु मध्ये इलेक्ट्रान् प्रोटान् न्यूट्रान् इव यत् क्षराक्षर सृष्टि विषये उक्तमस्ति, तत् शरीरम् इत्युक्ते क्षेत्रं। तर्हि क्षेत्राणि भिन्नानि, किन्तु सर्वेषु क्षेत्रेषु एकः एव क्षेत्रज्ञः तदेव क्षेत्र क्षेत्रज्ञ विचारः। तत्र तत् समानः एव अस्ति वा इति विषयः अवशिष्टः। अतः 13 अध्याये तस्य उपस्थापनं करोति, तस्य विषये वदति। किं तत्र यथा तत्र उक्तमस्ति क्षराक्षर विचारे, क्षर अक्षर इति विषये यद् उक्तमस्ति, तर्हि सृष्टेः कमपि वस्तुं यदि वयं स्वीकुर्मः तर्हि तत्र मूलतत्त्वम् एकमेव ब्रह्मतत्त्वम् अस्ति। तदेव तत्त्वम् अत्रापि शरीरेषु अपि क्षेत्रेषु क्षेत्रज्ञरूपेण समानमेव इति वक्तुं 13 अध्यायस्य प्रारम्भः जातः। तर्हि एतत् सर्वं ज्ञानविषये सर्वम् उक्तमस्ति। ज्ञान तथा विज्ञानविषये एकमेव मूलब्रह्मतत्त्वम् अस्ति, ततः एव विस्तारः सृष्टेः जातः। प्रकृत्याः कारणेन प्रकृतिं सर्वं करोति इति सर्वं तस्य विषये 13 अध्याये भगवान् वदति। अतः एतत् पृष्ठभूमिः अत्र अस्ति। प्रथमं तु कर्म करणीयं, नियतं कर्म करणीयं, न तु केवलं नियतं कर्म, अपि तु कर्मयोगः आचरणीयः। कर्मयोगः इत्युक्ते भगवता दत्तं यत् कार्यं तद् भगवते समर्प्यम् इत्युक्ते भगवतः मूलज्ञानं ज्ञानविज्ञानविषये ज्ञानं प्राप्य ज्ञानमूलकं पुनः तस्य उपरि श्रद्धां स्थापयित्वा भक्तिमार्गेण भक्तिमूलकं ज्ञानमूलकं भक्तिप्रधानं कर्मयोगः आचरणीयः इति एकः एव विषयः। तदर्थं प्रथमेषु 5 वा 6 श्लोक अध्यायेषु कर्मविषये अधिकम् उक्त्वा तस्य बुद्धेः समत्वं प्राप्तुम् उपायं रूपेण 6 अध्याये उक्त्वा ज्ञानविज्ञानविषये 7 अध्याये उक्त्वा प्रारम्भं कृत्वा 8 अध्याये तस्य विस्तारं कृत्वा 9 अध्याये भक्तिविषये पुनः उक्त्वा 10 अध्याये 11 अध्याये तस्य रूपकरूपेण दर्शयित्वा, तर्हि कुत्र कुत्रचित् तस्य सगुणरूपं विषये उक्त्वा कथं ज्ञातव्यम् इति विषये 11 अध्यायपर्यन्तम् उक्त्वा पुनः 12 अध्याये तस्य भेदः नास्ति एव, मार्गः भिन्नः किन्तु उद्दिष्टम् एकमेव समानमेव इति उक्त्वा इदानीं पुनः तस् ज्ञानविज्ञानविषयस्य विषये यः प्रारम्भः 7 अध्याये जातः तस्य एव विस्तारः पुनः अत्र 13 अध्याये करोति। तत्र चराक्षरविचारः जातः, अत्र क्षेत्रक्षेत्रज्ञविचारः समानः एव। सृष्टिमध्ये किमपि वस्तुं स्वीकुर्मः तत्र मूलतत्त्वं यदस्ति तदेव शरीरेषु अपि भिन्नेषु शरीरेषु अपि वा क्षेत्रेषु अपि, शरीरम् इत्युक्ते क्षेत्रं, तर्हि प्रत्येकं क्षेत्रे क्षेत्रज्ञरूपेण मूलतत्त्वं यदस्ति
तत्समानमेव पिण्डितेच ब्रह्माण्डी ब्रह्माण्डी यद् यत् अस्ति तदेव पिण्डी इत्युक्ते शरीरे पिण्डितेच ब्रह्माण्डी इति तत्त्वम् अस्ति तस्य विषये 13 अध्याये प्रारम्भं कुर्मः तदा प्रथमं शरीरं किं तर्हि पुनः क्षेत्रज्ञ किम् इति विषये अत्र स्पष्टीकरोति अथ 13 श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रम् इत्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः तर्हि अत्र हे कौन्तेय इदं शरीरं क्षेत्रम् इति अभिधीयते इति उच्यते इति कथ्यते किं कथ्यते जनाः किं कथयन्ति इदं यत् शरीरमस्ति तदेव क्षेत्रम् ये क्षयति अनेन इति क्षेत्रं जे नष्ट केलं जातं ते क्षेत्रं त्याचा क्षीण होत राहतो ते क्षेत्रं क्षेत्रम् इत्युक्ते तत्र स्ट्रन् प्रत्ययः अस्ति तर्हि स्ट्रन् प्रत्ययेन किं क्षयते अनेन इति करणार्थे स्ट्रन् प्रत्ययः अस्ति करण इत्युक्ते साधनं येन क्षयते क्षीयते इत्युक्ते नष्टं भवति इत्युक्ते यत् नश्वरं यदस्ति यत् क्षरम् अस्ति अक्षरं नास्ति तदेव शरीरम् इदं शरीरं क्षेत्रम् इति उच्यते एतद् यः वेत्ति तर्हि यत् क्षेत्रमस्ति शरीरमस्ति तस्य ज्ञानं कस्य कृते अस्ति यस्य कृते अस्ति तस्य नाम क्षेत्रज्ञः तर्हि अन्वयं पश्यामः कौन्तेय इदं शरीरं क्षेत्रमिति अभिधीयते एतत् यः वेत्ति एतत् शरीरं यः वेत्ति यः जानाति तं क्षेत्रज्ञः इति विदः प्राहुः तं क्षेत्रज्ञः इति तद्विदः प्राहुः प्राहुः इत्युक्ते वदन्ति ते वदन्ति के वदन्ति विदः वदन्ति विदः इत्युक्ते विद धातु अस्ति तर्हि तस्य एतत् कर्तरि क्विप् समासः तत् विदन्ति तत् जानन्ति इति तद्विदः इति कर्तरि क्विप् उपपत् समासः अस्ति विद इत्युक्ते जानाति विद इति धातु तर्हि तस्य वेत्ति इति लट् लकारस्य प्रथमे पुरुषे एकवचनं भवति वेत्ति वदति इति अर्थे आणि ते तद्विदः वेत्ति प्राहुः प्राहुः इत्युक्ते अपि वदन्ति वेत्ति इत्युक्ते जानाति तं यः जानाति सः क्षेत्रज्ञः इति विद्वांसः वदन्ति पुनः तर्हि यत् क्षीयते यत् नष्टं भवति तत् शरीरं तत् शरीरस्य यः ज्ञाता अस्ति तत् क्षेत्रज्ञः इति क्षेत्रज्ञ तथा क्षेत्रं विषये उक्तमस्ति प्रथमे श्लोके अनन्तरं क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यतज्ज्ञानं मतं मम इति तर्हि इदानीं सः किं वदति तत् क्षेत्रज्ञं अन्वयं पश्यामः भारत सर्वक्षेत्रेषु क्षेत्रज्ञं च अपि मां विद्धि यत् क्षेत्रक्षेत्रज्ञयोः ज्ञानं तद्ज्ञानं मतं मम तर्हि माम् एव हरि ओम् तर्हि हे भारत सर्वक्षेत्रेषु सर्वशरीरेषु क्षेत्रज्ञं यः क्षेत्रं जानाति इति क्षेत्रज्ञः सः मामेव विद्धि जानीहि अहम् इत्युक्ते तद् ब्रह्मतत्त्वं यत् पुरुषः मूलतत्त्वं तदेव अहमेव अस्मि क्षेत्रज्ञरूपेण अत्र भगवान् किं वदति
तत्र विविधेषु शरीरेषु आत्मारूपेण यद् यत् तत्त्वमस्ति, आत्मारूपेण वा क्षेत्रज्ञरूपेण, क्षेत्रज्ञा वा आत्मा, सः अहमेव अस्मि, अहमेव इत्युक्ते तद् ब्रह्मतत्त्वमेव। तर्हि तत् अद्वैत यद् अस्ति तद् अहमेव पुरुषः ब्रह्मतत्त्वमेतत् सर्वम् अहमेव इति विद्धि, इति जानीहि इति वदति। तर्हि सर्वक्षेत्रेषु सर्वाणि क्षेत्राणि सर्वक्षेत्राणि सर्वदारयः क्षेत्रं जानाति इति क्षेत्रज्ञः। तर्हि तत्र कर्तरि क उपपदसमासः, क इति प्रत्ययः कर्तरि कर्तृर्थे भवति। अतः क्षेत्रं जानाति इति क्षेत्रज्ञः। सर्वेषु क्षेत्रेषु क्षेत्रज्ञः अहमेव इति जानीहि इति भगवान् वदति। अहमेव इत्युक्ते तत्र एव प्रत्येकं शरीरे यद् यद् आत्मारूपेण क्षेत्रज्ञः अस्ति सः तदेव ब्रह्मतत्त्वमस्ति, यत् मूलतत्त्वमस्ति। नरेंद्र मोदी महोदयस्य शरीरे अपि तदेव ब्रह्मतत्त्वमस्ति। तथा अततायिनः ये सन्ति तेषां शरीरे अपि तदेव ब्रह्मतत्त्वमस्ति। कः भेदः? भेदः तु शरीरे अस्ति। अपरा प्रकृति मध्ये यद् यदस्ति तत्र भेदः इति। तर्हि किन्तु क्षेत्रज्ञः तु समानः एव इति। अतः क्षेत्रमित्युक्ते किं, तत् कीदृशमस्ति इति विषये अग्रे वदति। क्षेत्रं, प्रथमं क्षेत्रमित्युक्ते इदं शरीरं, तत् क्षेत्रं। तत् क्षेत्रं कीदृशमस्ति तस्य वर्णनम् आवश्यकमस्ति। पुनः क्षेत्रस्य विकारः के के, कस्मात् किं भवति, कुतः निर्मितमस्ति, क्षेत्रज्ञः कः, तस्य प्रभावः कः इति विषये अनन्तरं वदति। तर्हि तत्क्षेत्रं यच्च यादृक् यद्विकारी यतस्य यत् स च यो यत्प्रभावस्य तत्समासेन मे शृणु। तर्हि यादृक् म्हणजे कीदृशः, कथमस्ति इति विषये। तर्हि यद्धर्मविशिष्टं च, म्हणजे कथमस्ति तस्य रूपं किं, किं वा तस्य वर्णनम् इति वदामः चेत् यादृक् दशे आहे, दश यथा अस्ति तथा यादृक्। तत् क्षेत्रं यत् च यादृक् च याद्विकारी यतः च यत् सः च यः यत् प्रभावः च तत् समासेन मे शृणु। तत् संक्षेपेण शृणु। प्रथमम् एतस्मिन् वाक्ये क्रियापदमस्ति शृणु। कथं शृणु? समासेन शृणु। थोडक्यात संक्षेपेण तत् शृणु। कुतः शृणु? मत्तः शृणु, मे शृणु, माझ्याकडून ऐक आता, माझ्याकडून ते सर्व ऐक। किं तत्? तत् किं? तत् तत् यत् क्षेत्रमस्ति, तत् क्षेत्रं यत् च जे आहे ते, यादृक् च जसे आहे तसे, याद विकारी ज्याच्यापासून त्याच्यात विकार होतात, के विकारः, यतः कुठून विकार होतात, कस्मात् भवन्ति, तत् सर्वं पुनः तत्र तस्य प्रभावः कः, क्षेत्रज्ञः कः, तस्य प्रभावः कः इति सर्वम् इदानीं वदामि। तर्हि यत् एतस्मिन् श्लोके एतत् उक्तमस्ति, क्षेत्रमित्युक्ते किं, तत् कीदृशमस्ति, यथा अस्ति तथा। तत्र केवलम् अतिशयोक्तिवर्णनं न करोमि, यथा अस्ति तथा। तर्हि क्षेत्रस्य विकारः के, क्षेत्रः अविकारी नास्ति, विकाराः भवन्ति। यदा जन्म भवति तदा बालकः अस्ति, अनन्तरं शरीरे परिवर्तनं भवति, अन्ते यौवनं जरा इति सर्वं तत्र परिविकाराः भवन्ति। कथं भवन्ति ते, कस्मात् भवन्ति, पुनः तस्य ज्ञानं कस्य भवति, तर्हि तस्य प्रभावः कः इति विषये इदानीं भगवान् वदिष्यामि।
तर्हि एतस्य अध्यायस्य उपस्थापनमत्र कृतमस्ति अत्र प्रस्तावना एतस्मिन् अध्याये अहं किं वदामि इदानीं वदिष्यामि अत्र क्षेत्रज्ञ इत्युक्ते किं क्षेत्रम् इत्युक्ते किं क्षेत्रं कथमस्ति तस्य कथं विकाराः भवन्ति के विकाराः तस्य एतत् सर्वम् अहम् इदानीं वदामि तर्हि अग्रे हरि ओम् नमस्ते महोदय क्षम्यताम् अत्र अस्मिन् श्लोके पदार्थमध्ये तत् समासेन अस्य स्पष्टीकरणं नास्ति तत् समासेन इत्युक्ते किम् तत् इत्युक्ते तत् तस्मिन् विषये समासेन इत्युक्ते समासेन इत्युक्ते संक्षेपेण थोडक्यात् संक्षेपेण एकत्रितपणे इति अपि अर्थः भवति समासेन इत्युक्ते एकत्रित कृत्वा अपि समास कृत्वा समासं वयं वदामः समास एकत्रीकरण समासेन सर्व एकत्र करून सांगेन आणि थोडक्यात असा संक्षेपेण इति अपि अर्थः भवति अर्थद्वयं भवति अग्रिमे श्लोके अर्थः भिन्नः भवति अतः तत्रापि समासेन इति शब्दः आगच्छति तत्र एकत्वेन इति अर्थः सगळे एकत्र करून मी तुम्हाला सांगतो सगळं असं महोदय एकत्रितं कृत्वा न एकत्रितं कृत्वा म्हणजे क्षेत्रज्ञ वेगळा विषय क्षेत्रज्ञ विषय हा सगळं मी तुम्हाला एकत्र करून तुम्हाला सांगतो हो असा अर्थाने पण आहे आणि थोडक्यात सांगतो इति अर्थाने पण आहे म्हणजे सगळं संक्षेपेनं सांगतो धन्यवाद संक्षेप म्हणजे एकाच दृष्टीत तुम्हाला सगळं येईल असं सांगतो एका ग्लान्स मध्ये एका दृष्टीमध्ये सर्व तुम्हाला कसं दिसेल असं सगळं एकत्रितपणे सांगतो वेगवेगळ्या ठिकाणी वेगवेगळं बघायची गरज नाही इथंच सांगतो सगळं एकत्र हा मूळ अर्थ आहे आणि त्याचा आपण थोडक्यात इति अर्थ स्वीकर्तुं शक्नुमः आता तत्र एतस्य वर्णनं कुत्र कुत्र अस्ति भगवान् वदति एतत् अहं नूतनं किमपि न वदामि एतत् सर्वम् आदौ एव उक्तमस्ति केन उक्तमस्ति ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदश्चैव हेतुमद्भैर्विनिश्चितैः अत्र तद् इदं यत् अहं वदनस्मि तद् विविधैः छन्दोभिः ऋषिभिः हेतुमद्भिः विनिश्चितैः ब्रह्मसूत्रपदैः च एव बहुधा पृथक् गीतम् विविधैः छन्दोभिः अत्र ऋषिभिः तत्र उपनिषदः सन्ति उपनिषदः इत्युक्ते अस्माकं ऋषयः बहु चतुराः चिन्तनशीलाः तैः प्रदीर्घं चिन्तनं कृत्वा यथा यथा एकैकं ऋषेः मनसि यद्यद् आगतं तत् तैः उक्तमस्ति तदस्ति उपनिषत् उपनिषत् पार्श्वे स्थित्वा यत् श्रुतं तदुपनिषत् तर्हि उपनिषदः कीदृशः तत्र एकत्रितं सर्वं नास्ति यदा यदा कस्यापि ऋषेः मनसि यद् आगतं तत् सर्वं तत्र उक्तं तादृशम् उपनिषदः विस्तृतः सन्ति पुनः तत्र किञ्चित् सम्भ्रमः अपि भवति कुत्रचित् एकम् उक्तमस्ति विरुद्धं द्वितीयस्थाने उक्तमस्ति विरुद्धं मूलतः विरुद्धं नास्ति किन्तु तत्र भासते तादृशं विरोधाभासः भासते अतः पुनः एकसूत्रता अपि नास्ति तत्र कुत्रचित् मध्ये एव एकः विषयः मध्ये एव द्वितीयः विषयः मध्ये एव तृतीयः विषयः तादृशम् उपनिषत्सु सन्ति अतः बादरायणः वा व्यासमुनिः तेन किं कृतं मुनिना किं कृतं तत्र एकत्रितं कृत्वा तस्य रचना कृता यथा संस्कृतस्य व्याकरणस्य पतञ्जलि पाणिनिमहोदयेन सर्वं सुसूत्रं कृतम् एकत्रितं कृतं नियमबद्धं कृतं पाणिनिना नूतना भाषा न निर्मिता या भाषा तत्र आसीत् तस्याः एव सुसूत्रीकरणं कृतं
एकत्रितं स्थापितं नियमबद्धं कृतं तेन अन्यत्र परिवर्तनम् अनन्तरं न भवेत्। तथैव कुत्रचित् एकेन ऋषिणा एतदुक्तं, द्वितीयेन द्वितीयमुक्तं, तृतीयेन तृतीयमुक्तं, विषयः भिन्नः, समयः भिन्नः, सर्वं भिन्नं भिन्नम् अस्ति, किन्तु उपयुक्तम् अस्ति। सर्वं तु बहु सुवर्णमेव। थोडक्यात सांगायचं म्हणजे सोन्याचे कुठेतरी इकडे एक तुकडा, दुसरीकडे दुसरा तुकडा, एक 1 किलोचा, दुसरा अर्धा किलोचा, तिसरा काही ग्रामचा, असे सगळे तुकडे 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 पडलेले आहेत. त्या सगळ्या तुकड्यांना एकत्रित करून मस्तपैकी त्याचा हार बनवला ब्रह्मसूत्रमध्ये. पाणिनी येतेन यथा पाणिनीना संस्कृते कृतं तथा व्यासमुनिना अत्र कृतमस्ति, तर्हि तस्य नाम अस्ति ब्रह्मसूत्रम्. तर ब्रह्मसूत्रमध्ये तस्य एकत्रीभूतं कृतमस्ति सर्वं. तत्र पुन्हा काय म्हणतात त्याला योग्य क्रमाने ते मांडले सगळे. त्यामुळे एकेकं विषयं स्वीकृत्य एकेकं विषयं तत्र उक्तमस्ति. पुनः द्वितीयम् एकम् उदाहरणं वदामि. पाणिनिना यत् अष्टाध्यायी लिखिता अस्ति तत्रापि सूत्राणि आगच्छन्ति, किन्तु विषयाः भिन्नाः भिन्नाः सन्ति. लघुसिद्धान्तकौमुदीमध्ये किं कृतमस्ति, एकैकं विषयं स्वीकृत्य, उदाहरणार्थं समासः, तर्हि समासविषये के कानि कानि सूत्राणि सन्ति एकत्रितानि कृतानि. सन्धिनियमः, सन्धिनियमानां कृते के कानि कानि सूत्राणि तत्र एकत्रितानि कृतानि. विषयानुगुणं सूत्राणि लिखितानि लघुसिद्धान्तकौमुदीमध्ये. तथैव अत्रापि विषयं स्वीकृत्य अत्र ब्रह्मसूत्रे सर्वं लिखितमस्ति. तत्र क्षेत्रज्ञ विचारः अपि आगतः. कुत्रचित् तस्य न जानामि तत्र कस्मिन् अध्याये केषु श्लोकेषु तत्सर्वं, किन्तु अस्ति तत्र एषः विषयः अत्र आगतः इति ब्रह्मसूत्रे. अतः ब्रह्मसूत्रपदैः हेतुमद्भिः, तत्र हेतुः अस्ति. हेतुः योगमतु प्रत्ययः, हेतु येषाम् येषु अस्ति इति हेतुमत्. आणि हेतुमद्भिः इत्युक्ते तस्य हेतुपुरस्करं किमपि यत् कृतमस्ति तस्य हेतु अस्ति. तर्हि तत् तादृशं ये जनाः आसन् हेतुमद्भिः ब्रह्मसूत्रपदैः, ब्रह्मसूत्राणां पदानि ब्रह्मसूत्रपदानि तैः एतत् सर्वं वर्णितमस्ति. पृथक् पृथक् यद् उक्तमस्ति तथा एकत्रितमपि. बहुधा बहुविध पृथक् गीतमस्ति. प्रत्येकं ऋषिणा गीतमस्ति एकैकं. तत्र ब्रह्मसूत्रपदैः पुनः निश्चितं कृतं, विनिश्चितं कृतं. पुनः तत्र किमपि तु हेतुं स्वीकृत्य यत् यत् ऋषिभिः विविधैः छन्दोभिः विविधेषु स्थानेषु उक्तमस्ति तदेव हेतुं स्वीकृत्य हेतुमद्भिः ब्रह्मसूत्रपदैः यद् यद् उक्तमस्ति इति. विविधैः छन्दोभिः, छन्द इत्युक्ते वेद, वेद इत्युक्ते उपनिषदः. उपनिषदांमध्ये ये यत्र यत्र वेगवेगळ्या ठिकाणी वेगवेगळ्या पद्धतीने वेगवेगळ्या ऋषींनी जे सांगितलं आहे तेच व्यवस्थित प्लॅन करून हेतुमद्भिः म्हणजे काहीतरी विशिष्टम उद्दिष्टम ठेवून विनिश्चितैः काहीतरी निश्चित केलेल्या ब्रह्मसूत्रपदैः, त्याने ब्रह्मसूत्रपदामध्ये तेच एकत्रित केलंय. उपनिषद वाक्यैः च तीच सगळी उपनिषदाची व्यवस्थित प्लॅन्ड नियोजनपूर्वक एकत्रित करून हेतू पुरस्कार करून वेगवेगळ्या प्रकाराने बहुधा पुन्हा पृथक एकत्र पुन्हा वेगवेगळं असं जे जे गीतमस्ति तत् एतत् सर्वम् अहं वदामि. ऋषिभिः विविधैः छन्दोभिः ऋषिभिः हेतुमद्भिः विनिश्चितैः ब्रह्मसूत्रपदैः च
एव बहुधा पृथक गीतम, म्हणजे वेगवेगळ्या वेळेला वगैरे सांगितलंय, वेगवेगळं आणि एकत्रित अपि उत्तम असते. सह अयम क्षेत्रसंबंधीच क्षेत्रज्ञ संबंधीच विषय यद्यपि वसिष्ठादिभिः ऋषिभिः नित्य नैमित्तिक काम्य कर्म प्रतिपादकैः वेदैः युक्तियुक्तैः उपक्रमोपसंहार पर्यालोचनेन एकार्थकत्वेन निर्णितैः ब्रह्मसूत्रैः उपनिषद्वाक्यैः च ध्यानधारणादिविषयत्वेन पृथक् पृथक् एव निरूपितः तथापि संक्षेपेण कथयामि. म्हणजे हे जे क्षेत्रज्ञ विषयी जे ज्ञान आहे ते वेगवेगळ्या ऋषींनी वशिष्ठांसारख्या, पुन्हा वेगवेगळ्या वेदांमधून, म्हणजे नित्य कर्म, नैमित्तिक कर्म, कर्मकांड विषय म्हणजे पूर्वमीमांसामध्ये जे जे सगळं सांगितलंय, आणि ज्ञानकांडामध्ये म्हणजे वेगवेगळ्या याच्यामध्ये अशा सगळ्या उपनिषदांमध्ये म्हणजे वेदांमध्ये जे जे काही सांगितलं ते सगळं एका ठराविक हेतूनी एकत्रित करून त्याला उपक्रमोपसंहार पर्यालोचन, उपक्रम म्हणजे एम ऑफ द स्टडी, काय उद्दिष्ट, उपसंहार म्हणजे कन्क्लुजन. मी जे पुन्हा पुन्हा सांगतो की उपसंहार, उपक्रम गीतेचा काय होता, गीतेचा उपसंहार काय झाला, आणि पर्याय काय निघाला म्हणजे कन्क्लुजन. या पद्धतीने सगळ्याचा एकत्रित व्यवस्थित विचार करून आणि निर्णय करून या सगळ्यांच्या ऋषींच्या वेगवेगळ्या वेळी सांगितलेल्या गोष्टी ज्या आहेत त्याच्यामध्ये वेगवेगळे विचार येतात, वेगवेगळ्या वेळी येतात, आपल्याला ते वेगवेगळे वाटतात. पुन्हा संदर्भरहित आपण जर ऐकलं तर हे काहीतरी वेगळंच बोलतायत असं वाटतं, त्याच्यात विरोधाभास दिसतो. सगळी उपनिषद अशी वेगवेगळी वाचली तर. म्हणून त्यांनी त्याचं व्यवस्थित एकत्रित करून त्यात कुठेही भेद नाही, सगळ्यांना एकच सांगायचंय वगैरे वगैरे, अशा हेतूने व्यवस्थित नियोजनबद्ध केलेल्या, पुन्हा पुन्हा वेगवेगळ्या विषयात अशा पुन्हा पण एकत्रित असलेल्या, वेगवेगळ्या वेळेला वेगवेगळं सांगितलेलं असं जे आहे ते पुन्हा एकत्र करून व्यवस्थित त्या ब्रह्मसूत्रात जे सांगितलंय ते मी तुला सांगतो. किती अर्थ तर एकत्र रूपेण वदिष्यामि इति अर्थ इति अहं वदामि. नमो नमः. हा, अत्र उपक्रम उपसंहार पर्यालोचनेन तर्हि हा, तर्हि तत्र किमस्ति, उपक्रमः कस्यापि पुस्तकस्य यदि परीक्षणं वयं कुर्मः पुस्तकस्य वा यथा वयं तत्र सायंटिफिक स्टडी कुर्मः तस्यापि सायंटिफिक पेपर वयं लिखामः, जर्नल मध्ये तस्य प्रकाशितः भवति, तत्र एषा एव पद्धतिः अस्ति सर्वत्र. स्टडी उदाहरणार्थम एक औषध आहे, ते औषध या अमुक अमुक रोगावरती उपयुक्त आहे हे मला वाटतं, पण मी सिद्ध नाही केलं ते. मग मी सिद्ध करण्यासाठी काय केलं पाहिजे, त्याच्यासाठी सायंटिफिक स्टडी केली पाहिजे. त्याच्यासाठी मटेरियल मेथड्स असतात. म्हणजे अमुक 50 लोक घेतले, 25 लोक, 25चे 2 गट केले, 25तल्या या लोकांना हे दोन्ही गट सारखे आहेत, त्यांचं वय सारखं, इतर कुठलाही भेद त्यांच्यामध्ये नाही, प्राथमिक इतर हा आजार सोडून इतर सगळ्या गोष्टी दोघांच्याही सारख्या आहेत. एक लंगडा एक पांगडा असं नाही चालणार, एक डोळस एक, यांचे सगळ्यांचे हे बाकी सगळ्या गोष्टी सारख्या आहेत, फक्त बदल एवढ्या औषधात आहे. हे करून मग त्यांच्यामध्ये त्याचे परिणाम बघणं, आणि ते परिणाम बघितल्यानंतर मग ते परिणाम स्टॅटिस्टिकली सिग्निफिकंट आहेत की नाही हे दाखवणं, आणि मग माझं जे तत्वज्ञान मी जे काही ठरवलं सांगितलं होतं की हे औषध याला उपयुक्त आहे हे सिद्ध करून देणं, आणि मग त्याचं कन्क्लुजन. आता ही जी एक स्टडीची पद्धती असते तीच पुस्तक परीक्षणाची पण असते. म्हणजे त्याच्यामध्ये हा जो पेपर आपण सायंटिफिक जर्नलमध्ये पाठवतो तिथे आपल्याला पहिल्यांदा एक समरी लिहावी लागते थोडक्यात पहिल्यांदा, मग एक वाढवलं जातं. तर पहिल्यांदा इंट्रोडक्शन असतं, त्यामध्ये उपक्रम हा असते. म्हणजे हे मी स्टडी कशासाठी करतोय,
किंवा हे पुस्तक कशासाठी लिहिलेलं गेलंय किंवा या पुस्तकात कोणता विषय मांडायचा आहे, त्याला उपक्रम असं म्हणतात. मग उपसंहारा म्हणजे त्याच्यानंतरच शेवटी त्याचं डिस्कशन म्हणतात त्याला. म्हणजे पहिल्यांदा इंट्रोडक्शन लिहितो, कशासाठी मी केलं ती उपक्रम. अनंतरम मटेरियल मेथड, मी याच्यासाठी काय काय मेथड्स वापरल्या या स्टडीसाठी ते सांगतो. मग ऑब्झर्वेशन्स आपण सांगतो, म्हणजे त्याच्यात मला काय काय दिसलं, जसं दिसलं तसं, कुठलंही बायस त्याच्यामध्ये ओपिनियन न देता हे मला दिसले गोष्टी, म्हणजे या औषधाचे परिणाम मला या हार्ट रेटवर असे दिसले, याच्यावर असे दिसले, त्याच्यावर असे दिसले, ही सगळं ऑब्झर्वेशन टेबल. आता त्या ऑब्झर्वेशनचं इंटरप्रिटेशन त्याला डिस्कशन म्हणतात. म्हणजे पहिल्यांदा इंट्रोडक्शन, मटेरियल्स मेथड, मग ऑब्झर्वेशन्स आर नेव्हर रॉंग, दे आर ऑलवेज राईट. इंटरप्रिटेशन बदलू शकतं, ऑब्झर्वेशन कधी ते सेमच असतं, त्याचं इंटरप्रिटेशन तुम्ही कसं करता महत्वाचं असतं. मग ते सगळं डिस्कशन मध्ये येतं की हे अशी ऑब्झर्वेशन दिसली, ही अशी अशी झाली, अशी अशी नव्हती झाली, अमुक स्टडीमध्ये तशी दिसत होती, तमुक स्टडीमध्ये तशी झाली होती, मग त्यांच्यात आणि आमच्यामध्ये बदल का दिसतोय, कारण त्यांच्यामध्ये असं असं होतं वगैरे, हे सगळं डिस्कशन येतं. आणि शेवटी त्याचं समरी येत, हे सगळं हे विचार केल्यानंतर आणि अल्टिमेटली येतं कन्क्लुजन. म्हणजे याच्यातून शेवटी झालं सगळं, ऐकलं रे तुझं, तुला सांगायचंय काय, शेवटी थोडक्यात सांग, ते कन्क्लुजन की हे औषध उपयुक्त आहे. हे महत्वाचं असतं ते कन्क्लुजन. म्हणजे तू युद्ध कर, हे कन्क्लुजन शेवटी झालं. सगळं सांगितलं मध्ये. पहिल्यांदा म्हणजे ही जी सुद्धा स्टडी म्हणून आपण जर धरलं गीतेकडे, तर पहिल्यांदा उपक्रम हा कहा अर्जुनस्य शंका, कर्मणा बंधनम भवती, कर्म करणीयम वा न करणीयम, तेन पुन्हा घोर कर्म करणीयम वा कर्मे तदर्थम कः उपायः इति विषये भगवान वदति इति इंट्रोडक्शन अभवत उपक्रमः. तेन भगवद्गीता सांगायला सुरुवात केली. मग ती मटेरियल मेथड्स मध्ये काय की त्याचं जे वर्णन वेगवेगळं त्यांनी सांगितलं, हे ज्ञान मार्ग काय, ज्ञान विज्ञान काय, भक्ती मार्ग काय, हे सगळं जे तीन गोष्टी आल्या, हे सगळं मटेरियल्स अँड मेथड्स मध्ये आलं. मटेरियल नंतर ऑब्झर्वेशन्स आली, म्हणजे त्याच्यात काय की अर्जुनाने प्रत्यक्ष काय केलं हे ऑब्झर्वेशन्स आले. की मग सगळं झाल्यावर अर्जुन म्हणाला, हे सगळं तुझं ऐकल्यानंतर माझा सगळा संदेह निघून गेलेला आहे आणि मी करिष्ये वचनम तव, हे त्याचं हे ऑब्झर्वेशन्स आपण बघितले. अर्जुनाने सगळं ऐकलं, पुन्हा बघितलं, हे सगळे ऑब्झर्वेशन. पण डिस्कशन मध्ये म्हणजे त्यांनी हे सगळं सांगितलं, त्याला सुरुवात कुठे केली, हे जे मी आज पहिल्यांदा त्या प्रत्येक वर्गाच्या आधी मी जे काही बोलतो ते सगळं असतं डिस्कशन ओनली. हे कशी सुरुवात केली, कसं झालं, कुठे कुठे आलं, हे सगळं डिस्कशन मध्ये. आणि अल्टिमेटली कन्क्लुजन, समरी आणि कन्क्लुजन. कन्क्लुजन काय, युद्ध केलं, हे कन्क्लुजन. उपक्रम हा उपसंहार इत्युक्ते फायनल डिस्कशन, आणि कन्क्लुजन इत्युक्ते पर्याय. तत्र किम उपक्रम उपसंहार पर्यालोचना किम उपक्रम उपसंहार पुनः तत्र पर्यायः तर्हि किं कृतः, क्रिया किं कन्क्लूजन. महोदय, उपक्रमः अस्ति अर्जुनस्य शङ्का निवारणं, बरोबर ना? शंका निवारणं न तेन किं करणीयं, भगवतः इच्छा का आसीत्, अर्जुनेन युद्धः करणीयः, अर्जुनेन युद्धं करणीयम् इति भगवतः उद्दिष्टम् आसीत्. तदस्ति उद्दिष्टं, तद् उपक्रमः. तदर्थं किमर्थमेतदागतं तस्य प्रश्नः. अनन्तरं मेथडालॉजी इति तस्य एतत् सर्वं यत् मया उक्तमस्ति आदौ एव, तत् सर्वमस्ति मटेरियल्स् एण्ड् मेथड्स्. आलोचना तत्र तेन किं कन्क्लूजन इति अर्थे, अन्तिमे तस्य परिणामः. त्याच्यात राहिलं आलोचना. तत्र डिस्कशन, आलोचना इत्युक्ते डिस्कशन, आणि डिस्कशनं कृत्वा तस्य कन्क्लूजन. तादृशं
गीता रहस्यमध्ये प्रथमे भागे तदुक्तमस्ति टिळक महोदयेन तत्र अस्माकं या प्राचीनपरम्परा अस्ति पाश्चात्यै किमपि नूतनं न दत्तमस्ति अतः पुनः पुनः वदन् अस्मि अस्माकं या पद्धतिः एव आसीत् ईदृशी एव पद्धतिः सायंटिफिक मेथडॉलॉजिकल चिंतनम अस्माकं अस्ति एव आम्ही आता लिहितो पेपर आणि पब्लिश करतो जर्नल मध्ये आणि लॅन्सेट मध्ये पेपर आला वगैरे मोठं कौतुकाने छाती पिटून घेतो कॉलर ताट करतो आणि असं हे काय आज दिलेलं नॉलेज नाही आम्हाला ही पद्धत पूर्वापार आलेली आहे उपक्रमोपसंहारो इदानीं मम पूर्णतया स्मरामि तत् श्लोकः अस्ति सः तादृशः तत्र उक्तमस्ति तादृशी एव पद्धतिः अस्माकं परिपाटी एव अस्ति पूर्वजैः एव एतादृशं ईदृशं चिन्तनं कृतमस्ति ग्रंथस्य परीक्षणं कथं करणीयं कोणी काही ग्रंथ लिहिला म्हणून तो लगेच ऍक्सेप्ट करायचा का तर त्या ग्रंथ लिहिणाऱ्याचा उद्देश काय होता त्यांनी कसं लिहिलं आहे त्याच्यामध्ये काय पद्धती वापरल्या आहेत डिस्कशन कसं केलेलं आहे मग त्याच्यानंतर उपसंहार म्हणजे त्याच्यात समरी कशी केलेली आहे त्याच्यामध्ये आणि त्याचं पुन्हा कन्क्लुजन कसं काढलेलं आहे हे सगळं महत्वाचं विचार करून त्या ग्रंथाला किती महत्व द्यायचं हे ठरवायचं असतं लिहिणारा काय कोणी लिहिलं डॉक्टर शिदे पण वाटेल ते लिहितील पण ते लोकांना पटलं पाहिजे ना लिहायला काय मला लेखनी आणि कागद पुस्तिका पर्याप्तम आम लेखितुम शक्नोमी किंवा लेखितुम शक्नोमी तर त्याला आधार काय प्रमाण काय हे सगळं त्याच्यात जर लिहिलं नाही तर लोक ते सकाळच्या कामाला वापरतील ते पुस्तक डायरेक्ट टिश्यू पेपर म्हणून तर त्याला त्याचं काहीतरी घ्यायचं असेल तर त्याचं परीक्षण करणं महत्वाचं असतं की हे महत्वाचं आहे का आणि स्टँडर्ड जर्नलमध्ये जेव्हा आर्टिकल पब्लिश होतं तेव्हा या सगळ्याचा विचार केला जातो की कोणी पाठवत तर 100 लोक काय स्टडी पाठवत असतात तो पेपर प्रत्येक पब्लिश होत नाही त्याच्यावरती समवयस्करच जे आहेत ते म्हणजे तेच त्याच्यावरती बसतात आणि वेगवेगळ्यांना ते पाठवलं जातं ते प्रत्येक जण आपापली मतं मांडतो त्याच्यावरती आणि मग ते शेवटी एडिटर त्याच्यावरती विचार करतो आणि मग ते ऍक्सेप्ट होतं किंवा रिजेक्ट होतं आर्टिकल तेच पद्धत आपल्या याच ही पद्धत काय ही आताची जी जर्नलमध्ये ही पूर्वापार आलेली पद्धत आहे की प्रत्येकानं ऋषीमुनींनी काय जे वाटलं ते सांगितलं म्हणून सगळे ऍक्सेप्ट करायचे नाही त्याच्यावर वादविवाद व्हायचे वादे वादे तत्वबोधा वाद इत्युक्ते डिस्कशन आणि त्या डिस्कशन मध्ये म्हणजे मला असं वाटतंय ते का वाटतंय कसा बदल झालाय किमर्थम हे सगळं त्याच्यात त्याला सांगावं लागतं आणि त्याला पटवून द्यावं लागतं ते की हे बरोबर आहे हे आहे म्हणून हे आहे असं ते त्याला प्रत्येक गोष्टीला ते महत्व आहे आणि ती पद्धत आपली आहे ही पाश्चात्यांनी दिलेली पद्धत नाही हे मला पुन्हा पुन्हा टाचून सांगायचंय मम अपि लिखितानि किं पेपर वदामः निबन्धः मम लिखिताः निबन्धः शोधनिबन्धः 30 शोधनिबन्धः प्रकाशिताः जर्नल्स् मध्ये तर्हि तत्रापि ईदृशी एव पद्धतिः अस्ति किन्तु ईदृशी पद्धतिः आधुनिकी नास्ति इति मम कथनमस्ति ईदृशी पद्धतिः अस्माकं पूर्वजैः निर्मिता अस्ति पद्धतिः तत्र एतत् सर्वम् अस्माकं मीमांसकाः इति वदन्ति तेषां कृते ये चिन्तनं कुर्वन्ति चर्चां कुर्वन्ति ते मीमांसकाः ये मीमांसकैः निर्मितानि एषा पद्धतिः अस्ति अतः एतेन निश्चितं कृतमस्ति भगवान् अपि यदा वदति गीतायां तदा भगवान् अपि संदर्भं ददाति म्हणजे आम्ही ज्यावेळेला पेपर लिहितो त्यावेळेला मी म्हणतोय म्हणून नाही त्याला आधार द्यावे लागतात की अमुक अमुक जर्नलमध्ये अमुक अमुक आर्टिकल हे अमुक अमुक पेजवरती अमुक पेज पासून अमुक पेज पर्यंत अमुक साली आलेलं आर्टिकल हे प्रमाण प्रत्येक गोष्टीला तुमच्या प्रत्येक वाक्याला प्रमाण द्यावं लागतं तर लोक मानतील डॉक्टर शिदयांना अचानक बोधी वृक्षाखाली बसले आणि ज्ञान झालं बुद्धांसारखं आणि ते बोलले हे चालत नाही हे माझ्या या म्हणण्याला आधी हा आधार आहे मी एकदम अचानक मला वाटलं म्हणून असं हे औषध उपयुक्त आहे असं नाही
त्याच्यामध्ये आधी या लोकांनी प्रयोग केलेला आहे, हे आर्टिकल आलेले आहे, ह्याच्यात असं प्रयोग झाले, त्याच्यावरून आम्ही पुढे विचार केला, असं पुढे जावं लागतं. तर तेच इथे सुद्धा भगवान स्वतः ती पद्धत पाळतायत. भगवान म्हणतात मी आता जे काही क्षेत्रज्ञ विषय किंवा अक्षर विषय जे काही सांगतो आहे त्याला या ऋषींचा आधार आहे. या सगळ्या ऋषींनी वेगवेगळ्या वेळी ही जी सगळी उपनिषद सांगितलेली आहेत त्यांचं वेगवेगळ्या वेळी वेगवेगळ्या पद्धतीने पृथक जी सांगितलेली आहेत त्याचं एकत्रीकरण करून व्यवस्थित हेतू पुरस्कर काहीतरी निश्चय काढण्यासाठी, निर्णय काढण्यासाठी एकत्र करून हे जे व्यासमुनींनी केलेलं आहे ब्रह्मसूत्रांनी, ते मी तुला सांगतो आहे. म्हणजे भगवान सुद्धा त्याला रेफरन्स देत आहेत की हा रेफरन्स आहे बाबा माझ्या सांगण्याला. अर्जुनाला नुसतं मी सांगतोय म्हणून नाही, इथे भगवान ईदृशं वदति अस्माकं का किम याच्यासाठी हे प्रमाण देणं चाललंय त्यांचं की आता पुढे मी जे तुला सांगणार आहे क्षेत्रज्ञ विषयी किंवा ऑलरेडी जे ज्ञान विज्ञान विषय 7वे अध्याय सांगितलेला आहे ते सुद्धा, त्याच्या आधी पुन्हा 4थ्या अध्यायात सुद्धा भगवान प्रमाण देतात बघा. इदम जे हे योग मी तुला सांगितला तो काय मी आज तुला सांगतोय, आज तुला युद्धाला तयार करण्यासाठी काहीतरी नवीन रचून सांगतोय असं नाही. हाच योग मी विवस्वानाला सांगितलाय. मग विवस्वानाने तो मनुनी इक्ष्वाकुला वगैरे असं करत करत परंपरागत आलेला, मध्यंतरीच्या काळात लुप्त झालेला, मागे पडलेला हाच योग मी तुला सांगतोय. हे 4थ्या अध्यायातले सुद्धा काही श्लोकांमध्ये सुरुवातीला सांगितलं त्यांनी. म्हणजे प्रमाण देतात भगवान स्वतः पुन्हा प्रमाणाशिवाय कोणी काही बोलायचं नसतं. तुमच्या म्हणण्याला काय प्रमाण आहे, रेफरन्स काय, प्रूफ काय, हे प्रत्येकाला प्रूफ द्यावं लागतं. ते भगवान सुद्धा देत आहेत, हे महत्वाचं आहे. आणि ही पद्धत आपली आहे, हे महत्वाचं आहे आपल्या दृष्टीने. अभिमानास्पद हे आहे की तुम्ही आज हे कालचे आलेले लोक आम्हाला काय सांगता रो पाश्चिमात्य पद्धती. हे आमच्या लोकांनी ऑलरेडी म्हणजे स्वतः श्रीकृष्ण अशा पद्धतीने रेफरन्स देऊन बोलतायत. रेफरन्स शिवाय श्रीकृष्ण सुद्धा बोलत नाही, तर बाकीच्यांची काय कथा. हे महत्वपूर्ण आहे असतो. तरी आता हा एषः श्लोक असते एतत् प्रमाणमस्ति यथा 4थे अध्याये प्रारंभः कृतः प्रमाणेन कृतः अस्ति. अहं यद् वदन् अस्मि तत् ऑलरेडी सर्वम् अस्ति आसीत् एव इति. तथैव अत्र एतदस्ति, एतत् सर्वं मया यदुक्तमस्ति तस्य एतत् प्रमाणमस्ति. इदानीं किं वदन् अस्ति इति. एतत् सर्वम् आदौ प्रमाणमुक्तम्. एतत् क्षेत्रज्ञ इत्युक्ते किम्. इदानीं तस्य वर्णनं करोति. क्षेत्रं किम्, महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं संगाश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारम् उदाहृतम्. तर्हि अत्र सर्वाणि तत्त्वानि कानि कानि 25 तत्त्वानि यथा उक्तानि सन्ति तत्र एतत् वदति. प्रथमं किं, महाभूतानि, पञ्चमहाभूतानि. अनन्तरं तन्मात्रा पञ्च इत्युक्ते 10 अभवन्. अनन्तरम् अहङ्कारः, बुद्धिः, पुनः 10 इंद्रियाणि म्हणजे ज्ञानेंद्रियाणि कर्मेंद्रियाणि आणि मनः एकम, 10च एकम म्हणजे मनः. मग बुद्धी, अहंकारः आणि अव्यक्त इत्युक्ते प्रकृतिः, मूल प्रकृतिः. तत्र 24 उक्तमस्ति, तत्त्वानि उक्तानि सन्ति. तर्हि महाभूतानि अहंकारः, बुद्धिः, अव्यक्तम् एव च इन्द्रियाणि 5 इन्द्रियगोचराः च इत्युक्ते पञ्चतन्मात्रा. पञ्चतन्मात्रा, 5 ज्ञानेन्द्रियाणि 10 अभवन्, 5 महाभूतानि 15, 5 कर्मेन्द्रियाणि 20, मनः, बुद्धि, अहंकारः आणि प्रकृतिः 24 तत्त्वानि सन्ति. तर्हि एतत् सर्वम् अभवत्. अनन्तरं 6ठे श्लोके म्हणजे प्रथमं तु
अत्र स्पष्टमस्ति पंच महाभूतानि अहङ्कारः बुद्धिः अव्यक्तमेव च इन्द्रियाणि दशैकं दश एकम् इत्युक्ते मनः तत्र आगच्छति दश इन्द्रियाणि तथा एकं मनः आणि पंच इन्द्रियगोचरः इत्युक्ते तन्मात्रा पंचविषयः तत्र रस शब्द स्पर्श रूप गंध रस एते पंच विषयाः तन्मात्रा एतत् मिलित्वा विंशतिः अभवन् पंचविंशतिः पुनः तत्र प्रकृतेः समावेशं कृत्वा चतुर्विंशतिः तत्त्वानि अत्र अभवन् पुनः इच्छा द्वेष सुखं दुःखं एतेषां संघातः पुनः चेतना आणि धृतिः एतत् सर्वं भिन्नं रूपेण किमर्थम् उक्तमस्ति केचन एतस्य मनसः एव विकारः एते मनसः एव इच्छा द्वेष सुख दुःख एतत् सर्वं मनसः एव विकारः तर्हि मनसि एव तेषां समावेशः भवति अतः चतुर्विंशतिः एव तत्त्वानि पुरुषं विहाय उक्तानि सन्ति सांख्यैः किन्तु केचन जनाः वदन्ति एते सर्वे विकारः इच्छा द्वेष सुख दुःख एतत् सर्वं मनसः विकारः न सन्ति आत्मनः एव सन्ति इति केचन जनाः वदन्ति म्हणजे आत्म्याचे हे सगळे भाव आहेत म्हणून ते वेगळे राहून जाऊ नयेत त्यांच्या मनाने म्हणून भगवंतानी त्यांचा पण समावेश याच्यात केला आहे म्हणून एतत् सर्वं मिलित्वा एतत् सविकारं यस्य विकारः भवति तत् सविकारं विकारेण सहितं विकारसहितं क्षेत्रम् उक्तमस्ति मया उक्तमस्ति तर्हि उदाहृतम् इत्युक्ते उक्तम् तर्हि वाक्ये अस्ति उदाहृतं किम् उदाहृतं क्षेत्रम् उदाहृतं म्हणजे क्षेत्र इति उक्तमस्ति क्षेत्रम् इति उक्तमस्ति कथम् उक्तमस्ति समासेन उक्तमस्ति एकत्रितं कृत्वा अत्र समासेन इत्युक्ते सर्वम् एकत्रितं कृत्वा समूहरूपेण उक्तमस्ति कीदृशमस्ति सविकारमस्ति सविकारं समासेन क्षेत्रम् उक्तमस्ति किं किं तत्र सर्वम् आगच्छति एकनिमेष एकनिमेष तत्र किं किम् आगच्छति सुखम् इच्छा आगच्छति द्वेषः इच्छा अस्ति अतः न प्राप्यते तर्हि द्वेषः भवति इच्छा द्वेष सुखं भवति प्राप्यते चेत् सुखं भवति न प्राप्यते चेत् दुःखं भवति पुनः एतस्य सर्वस्य एकत्रितः संघातः म्हणजे समूहः संघातः इत्युक्ते समूहः एकत्रित समूहः संघः पुनः तत्र एतस्य व्यवहारः भवेत् अतः तत्र चैतन्यमस्ति चेतना पुनः तत्र धैर्यं धृतिः म्हणजे एकत्रितं स्थापयितुं धृतिः इति आवश्यकति एते सर्वे विकाराः सन्ति एतद् विकारसहितं यत् क्षेत्रमस्ति तद् मया संक्षेपेण एकत्रितं कृत्वा उक्तमस्ति इति भगवान् वदति एतत् तर्हि क्षेत्रस्य वर्णनं क्षेत्रे किं किम् अस्ति चतुर्विंशति तत्त्वानि क्षेत्रे सन्ति पृच्छतु इकडे मन या अर्थाने कुठला शब्द आहे मन दशैकं च एकं च दश एकं च म्हणजे ही 10 इंद्रिय आणि एक म्हणून मन म्हणजे 11 का टोटल 11 हा अच्छा अच्छा मन असा शब्द नाही वापरला इंद्रियामध्येच मन धरलंय त्यांनी अच्छा अच्छा म्हणजे 10 इंद्रिय आणि एक असं म्हणजे त्यांचा मालक इंद्रिय आणि त्यांच्यावरचा मॅनेजर असं म्हणून ते एकादश सांगितलं दशैकम म्हणजे 11 म्हणायचं ना हा दशैकम दश योग एकम अच्छा म्हणजे 11 ओके इंद्रिय आणि दश आणि एक असं आमां स्पष्टं जातं धन्यवाद 1 अधिक 10 असे इंद्रिय असं म्हटलं 1 अधिक 10 महोदय मनःषष्ठाणी इंद्रियाणी सांगितलेलंच आहे की हा मनःषष्ठाणी इंद्रियाणी सांगितलेलंच आहे की म्हटलं हो हा अग्रे
पञ्चदश अध्याये तर्हि स्पष्टमस्ति वा एतत् क्षेत्रस्य वर्णनमस्ति क्षेत्रं कीदृशम् इति उक्तमस्ति अनन्तरं एतत् यद् उक्तमस्ति तत् अस्ति सर्वं ज्ञानम् ज्ञानमित्युक्ते भगवतः यथार्थं स्वरूपं भगवतः यथार्थं स्वरूपं कीदृशमस्ति तत्र क्षेत्रमस्ति तथा क्षेत्रज्ञमस्ति अतः क्षेत्रज्ञः इत्युक्ते पुरुषः एकमेव ब्रह्मतत्त्वं मूलतत्त्वं ततः एव प्रकृतिः आगच्छति प्रकृतेः विस्तारः भवति अनन्तरं तत्र प्रथमम् अहङ्कारः आगच्छति बुद्धिः आगच्छति एक विस्तारः करणीयः इति बुद्धिः आगच्छति अहङ्कारः इत्युक्ते पृथक् पृथक् भावः आगच्छति पुनः मनः आगच्छति अनन्तरं पञ्च इन्द्रियाणि कर्मेन्द्रियाणि ज्ञानेन्द्रियाणि पञ्च तन्मात्रा विषयाः इन्द्रियगोचराः विषयाः अनन्तरं पञ्चमहाभूतानि एतेषां यदा सङ्घातः भवति तदा पूर्णं शरीरं भवति तथा सृष्टिः भवति सृष्टीमध्ये यदस्ति तदेव शरीरे अस्ति शरीरामध्ये फारसा बदल नाहीये म्हणजे आता इथे जे शरीर रामचंद्र शिंदेयांचं दिसतंय यांच्यामध्ये आणि या पुस्तकामध्ये आणि या कुठल्याही वस्तूमध्ये काही फरक नाहीये फरक काय आहे या शरीरामध्ये जे चेतना आहे ही चेतना याच्यात चेतना नाहीये आणि याच्यामध्ये चेतना आहे हा फरक आहे ही चेतना भिन्न आहे आणि हे एकत्रित धरून ठेवलेलं आहे हा संघात आहे हे शरीराचा संघात आहे पण हा जाणणारा क्षेत्रज्ञ भिन्न हा उपस्थः हा एतदस्ति क्षेत्रज्ञ आणि तस्य यत् ज्ञाता अस्ति तत् क्षेत्रज्ञः सः एव मामेव विद्धि म्हणजे पुरुषोत्तमः यदस्ति पञ्चदशे अध्याये पुरुषोत्तमः उक्तः अस्ति पुरुषः व ब्रह्मतत्त्वम् अहमेव तदस्मि अधिदेयः अहमेव अधिदेयः या देहामध्ये जो आहे तो मीच आहे म्हणजे तो जो क्षेत्रज्ञ आहे तो मीच आहे म्हणजे माझाच अंश आहे हे सांगितलेलं आहे परत इथे आणि एतत् सर्वं यदस्ति तत् मम एव एतत् सर्वं मिलित्वा एतत् रामचंद्र महोदयः यः अग्रे पृष्ठतः दृश्यते सः पञ्चमहाभूतानाम् अपरा प्रकृतिमध्ये यत् शरीरमस्ति तत् शरीरं तु अस्ति एव तत् क्षेत्रमस्ति तत् क्षेत्रं यः जानाति सः ज्ञाता अस्ति क्षेत्रज्ञः तस्य ज्ञानम् अग्रे आगच्छति तत् क्षेत्रज्ञस्य ज्ञानम् इति विषये अग्रिमे श्लोके आगच्छति इदानीं केवलं क्षेत्रं विषये उक्तमस्ति किं महोदय वायुः उपस्थः इति किं कर्मेन्द्रियाणि वायुः इत्युक्ते न तानि कर्मेन्द्रियाणि वायुः इत्युक्ते गुदः न तत् किमस्ति अस्माकं ज्ञानेन्द्रियाणि कानि कानि पञ्चज्ञानेन्द्रियाणि कर्मेन्द्रियाणि कानि हस्त पाद उपस्थ वायुः तत् तादृशम् इंटेस्टाइन्स उपस्थ गुदद्वारः मूत्रद्वारः एते सर्वे कर्मेन्द्रियाणि मूत्रद्वारः मलद्वारः तथा हस्त पाद अन्यत् किं पंच कर्मेन्द्रियाणि पंच ज्ञानेन्द्रियाणि किं शंका अस्ति वा वायुः उपस्थः उपस्थ इत्युक्ते मूत्रद्वारः गुद इत्युक्ते मलद्वारः मलद्वार तथा मूत्रद्वारः मूत्रद्वार यो तात्पर्यं मध्ये अस्ति पृथिवी जलं तेजः वायु आकाश च इति पञ्चमहाभूतानि अहंकार महत् इत्युक्ते प्रकृतिः महन्नामिका बुद्धिः प्रकृतिः महन्नामिका बुद्धिः महत् नामिका बुद्धिः प्रकृतिः श्रोत्रं अत्र पंच कर्मेन्द्रियाणि कानि कानि श्रोत्रं त्वक् चक्षुः रसना घ्राणं च इति ज्ञानेन्द्रियाणि वाग् वाणी इति पञ्चमा इति वाणी वाक् पाणि हस्त पाद
पायुः वायुः नास्ति अत्र वायुः इति अहं श्रुतवान् अतः मम सम्भ्रमः जातः पायुः आणि उपस्थः इति तर्हि गुदद्वारः तथा मूत्रद्वारः इति पंच कर्मेन्द्रियाणि शब्द स्पर्श रूप रस गंध इति पंचतन्मात्रः इच्छादयः च सप्त एतेषां समूहः विकार विशिष्टः भवति तत्र विकारः भवति तत् क्षेत्रम् इति कथ्यते इति क्षेत्रस्य डेफिनेशन् अस्ति क्षेत्रम् इत्युक्ते किम् अग्रे एतस्य ज्ञानम् इति उच्यते तर्हि तत् ज्ञानम् इत्युक्ते किम् अहं तु उक्तवान् कि तत्र ज्ञानं तस्य वर्णनं करोतु वर्णनम् अशक्यमस्ति यस्य ज्ञानं त्याला याचं ज्ञान झालंय बुवा कसं समजणार आपण ज्ञानम् इत्युक्ते तस्य शरीरस्य क्षेत्रज्ञस्य वा क्षेत्रस्य ज्ञानम् अभवत् क्षेत्रज्ञविषये ज्ञानम् अभवत् यत् अभवत् कथं ज्ञातुं शक्नुमः आमां यत् अभवत् तर्हि तत्र परिवर्तनं दृश्यते अतः अग्रिमः विषयः आगच्छति किं परिवर्तनं यस्य ज्ञानम् अभवत् तस्य परिवर्तनं स्वभावे कीदृशं भवति अतः अग्रे आगच्छति अमानित्वमदम्बित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधिर्दुःखदोषानुदर्शनम् आसक्तिरनभिष्वङ्गः पुत्रदारगृहादिषु नित्यञ्च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिर्व्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा एते पञ्चश्लोकाः ये सन्ति तत्र ज्ञानम् इत्युक्ते किम् इति विषये उक्तमस्ति प्रथमं ज्ञानं विषये अनन्तरं ज्ञेयं विषये वदिष्यति तर्हि एतत् प्रथमं तु क्षेत्रमिति उक्तमस्ति अनन्तरं क्षेत्रज्ञस्य यद् ज्ञानं तदेव ज्ञानमस्ति तद् ज्ञानं कथं ज्ञायते ज्ञानम् अभवति तर्हि तस्य परिणामं द्रष्टुं शक्नुमः म्हणजे तत्र वयं वायुं द्रष्टुं न शक्नुमः किन्तु वयं वायोः परिणामं द्रष्टुं शक्नुमः आपण वारा बघू शकत नाही बघू शकतो का ऑक्सिजन दाखवा बरं ऑक्सिजन बघू नाही शकत ना पण ऑक्सिजनचा परिणाम आपल्याला दिसू शकतो ऑक्सिजन काढून टाकला तर 1 मिनिटात काय होईल लगेच लक्षात येईल आपल्या ताबडतोब म्हणजे परिणाम बघू शकतो पण प्रत्यक्ष बघू शकत नाही मग हे ज्ञान प्रत्यक्ष नाही बघू शकत मग त्याचा परिणाम काय तो बघून आपण ज्ञान झालं की नाही ठरवू शकतो म्हणजे इथे प्राणवायू आहे का नाही हे कशावरून ठरवू तो माणूस जिवंत आहे म्हणजे प्राणवायू आहे तो प्राणवायू नाही का तो गेला समजा की संपलं प्राणवायू नाही पण प्राणवायू प्रत्यक्ष बघू शकत नाही तसं हे भगवतः स्वरूपम प्रत्यक्षम वक्तुं न शक्नुमः ज्ञानम दाखवा बरं किती किलो ज्ञान झालं तुम्हाला 20 किलो झालं का 30 किलो झालं किती लाल रंगाचं ज्ञान झालं का पांढऱ्या रंगाचं झालं असं काही वर्णन त्या ज्ञानाचं करता येत नाही पण त्याचा परिणाम बघू शकतो म्हणजे ज्याला ज्ञान झालेलं आहे म्हणून हा विषय इथे आला मध्येच हा विषय कुठून आला आतापर्यंत मध्ये ते चांगलं क्षेत्रज्ञ विषय सांगतायत आणि इतर सांगतायत हे मध्येच हा विषय हे गुण कुठून आले तर हे ज्ञान म्हणजे काय याच्याबद्दल सांगतोय ते ज्ञान म्हणजे ज्याला ज्ञान झालेलं आहे त्याच्यामध्ये कोणते कोणते गुण दिसतात 20 गुणाः तत्र सन्ति महोदय किं वक्तुम् इच्छति प्रष्टुम् इच्छति इदानीं पृच्छतु किमपि प्रष्टुम् इच्छति वा अस्तु तर्हि के गुणाः प्रथमं तु अमानित्वम् अत्र आत्मश्लाघारहित्यं मी इति न अमानित्वम् इत्युक्ते मी केलं इति न अहङ्कारः नास्ति इति
श्रेष्ठत्व, अभिमान बऱ्याच जणांना असतं, हे मी केलं, हे मी केलं, ते नाही. अदंबित्वम, ढोंग, दंभाचरणाचा हे. अहिंसा, शांती, मनस शांती, क्षमाभावा. आर्जवम, सरळपणा म्हणजे सरळ असणे. आचार्योपासनम, आचार्यस्य उपासनम. शौचम इत्युक्ते पावित्र्यम, शुद्धी. स्थैर्यम म्हणजे मनसा स्थिरता, चित्तस्य स्थिरता. आत्मविनिग्रह, मन इंद्रियावरचा कंट्रोल. इंद्रियार्थेषु वैराग्यम इत्युक्ते इंद्रियाणां पुरतः न गच्छति, पृष्ठतः न गच्छति, धावति. इंद्रियाणि कंट्रोल मध्ये सन्ति, नियंत्रणे सन्ति. तेषु वैराग्यमस्ति. एतत् मम कृते आवश्यकम्, एतद् आवश्यकम्, अत्यावश्यकम् इति सर्वं गच्छति, वैराग्यम् आगच्छति. अनहङ्कारः, अहङ्कारः नास्ति, अहम् इति कारः नास्ति. जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्, तस्य वैराग्यम् आगच्छति. जन्म मृत्यु एतत् संसारम्, एतत् सर्वं केवलं नाशवन्तमस्ति इति विषयः, इति विचारः. तत्र केवलं दोषजनकमेव अस्ति इति सर्वं, दुःखजनकमेव इति विचारः. दोषानुदर्शनं, तत्र सर्वं जन्म मृत्यु जरा व्याधि इति सर्वं दुःखजनकम् अस्ति इति विचारः आगच्छति. तत्र किं नश्वरम् अस्ति इति विचारः. अनन्तरं असक्तिः, कुत्रापि सक्तिः नास्ति, सक्तः नास्ति, असक्तिः. कुत्र कुत्र पुत्रदार गृहादिषु अनभिष्वङ्गः, तस्य एतद् यत् सर्वमस्ति, मम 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 पुत्रः, मम स्त्री, मम पत्नी, मम गृहं, मम धनम्, एतद् विषये आसक्तिः नास्ति, अनासक्तिः भवति. अनन्तरम् इष्टानिष्टोपपत्तिषु, इष्टमभवत् वा अनिष्टमभवत् तर्हि आपत्ति आगता वा, नित्यं समचित्तत्वं. तत्र चित्तस्य स्थिरता भवति कस्मिन्नपि प्रसङ्गे. मयि अनन्ययोगेन अव्यभिचारिणी भक्तिः, भगवती तस्य भक्तिः भवति, श्रद्धा भवति, विश्वासः भवति. अव्यभिचारिणी तत्र अन्यत्र किमपि न गच्छति, केवलं एकनिष्ठा भक्ति भवति. विविक्तदेशसेवित्वम्, अत्र एकान्त विविक्तदेशसेवित्वम् इत्युक्ते एकस्मिन्नेव स्थाने एकान्ते स्थित्वा, जनसम्पर्कं त्यक्त्वा सर्वत्र एकान्तस्थाने गत्वा, वने गत्वा वा तादृशं स्थितिः यत्र अस्ति तत्र गत्वा ध्यानं करोति. तत्र एव तस्य अभिलाषा भवति. एतस्य विश्वस्य कृते वैराग्यं भवति. अतः अनन्तरम् एक अव्यभिचारिणी भक्ति. अनन्तरं विविक्तदेशसेवित्वम्. अनन्तरं जनसंसदि अरतिः. जनसंसदि इत्युक्ते लोकानां समूहः, जनानां समूहः. तत्र आसक्ती नास्ति. लोकांच्या समूहामध्ये वैराग्यम, थोडक्यात मी इथे जाऊन सगळं पाहिजे असं नाही. अध्यात्म ज्ञान नित्यत्वम् अध्यात्मस्य विषये चिन्तनं नित्यं तस्य भवति. तत्र एव नित्यं स्थितिः भवति, भगवती एव समर्प्य सर्वं भवति. पुनः तत्त्वज्ञानार्थ दर्शनम्. सर्वत्र भगवतः स्वरूपं, परमात्मा या अस्ति तस्यैव स्वरूपं पश्यति. मत्परः भवति इत्युक्ते भगवत्परः एव भवति. आणि एतत् परिवर्तनं यदा दृश्यते, एते गुणाः 20 गुणाः सन्ति, ते यदा दृश्यन्ते तदा एव वक्तुं शक्नुमः इति ज्ञानम् अस्ति. एतत् ज्ञानम् इति प्रोक्तम्. अतः
अन्यथा यत् तत् अज्ञानम् ज्ञानं तत् अज्ञानं विषये अज्ञानम् इत्युक्ते स क्षेत्रज्ञः न जानाति क्षेत्रज्ञः यदा जानाति अहं बन्दिस्तः अहम् आवृत्तः केन कया आवृत्तः मायया आवृत्तः एतत् सर्वं माया अस्ति अहं तु मूलब्रह्मतत्त्वं तस्यैव अंशः अस्मि किन्तु इदानीम् आवृत्तः अस्ति अज्ञानेन आवृत्तः अस्ति अतः न जानाति अतः सर्वम् एते गुणाः न दृश्यन्ते तत्र सर्वत्र ममत्वम् अस्ति मम गृहं मम पत्नी मम गृह मम सर्वम् एतत् मम कृते आवश्यकम् एतत् सर्वं मम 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 चमे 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 इति विषये आसक्तिः भवति सर्वत्र पुनः समभावः न भवति सर्वत्र समदृष्टिः न भवति ज्ञानमेव नास्ति अतः इन्द्रियार्थेषु आसक्तः भवति सर्वम् आवश्यकं मद्यमपि आवश्यकं कारयानम् उत्तमं BMW अपि आवश्यकी सर्वं सर्वं तत्र आसक्तिः भवति पुनः न प्राप्यते चेत् किमपि कर्तुम् उद्युक्तः भवति हिंसामपि करोति एतत् सर्वं एते दुर्गुणाः दृश्यन्ते केन अज्ञानेन यदा दुर्गुणाः न दृश्यन्ते सद्गुणाः 20 गुणाः दृश्यन्ते तदा वक्तुं शक्नुमः एतस्य क्षेत्रज्ञः इदानीं जानाति अहम् एतत् सर्वं प्रकृतेः कारणम् अस्ति एतत् सर्वं यद् दृश्यते तर्हि तद् अस्ति ज्ञानम् अन्यत् किमस्ति तु अज्ञानम् अस्तु एते सर्वे गुणाः तत्र दृश्यन्ते तद् ज्ञानं विषये सर्वम् उक्तमस्ति इदानीं ज्ञेयं विषये वदति अत्र स्पष्टम् अस्ति वा सर्वं तर्हि अग्रे गच्छामः शङ्काः सन्ति चेत् पृच्छन्तु ज्ञानम् इत्युक्ते किम् इदानीं ज्ञेयम् इत्युक्ते किम् ज्ञानं ज्ञेयं तस्य ज्ञानम् इत्युक्ते ज्ञेयम् इत्युक्ते यः क्षेत्रज्ञः अस्ति ये जानावते ज्ञेयं ज्ञेयम् इत्युक्ते तत्र यत् प्रत्ययः अस्ति ज्ञा योग यत् प्रत्ययः कृत्यप्रत्ययः कृत्यप्रत्ययेषु एकः प्रत्ययः यत् सप्तकृत् प्रत्ययाः सन्ति वयं तु जानीमः कति के कृत्यप्रत्ययः के विस्मृतवन्तः वा तव्यत् अनियर् तवतु तव्यत् अनियर् केलिमर् अनन्तरं तवतु तव्यत् अनियर् केलिमर् अनन्तरं यत् क्यप् न्यत् इति सप्त कृत्यप्रत्ययाः सन्ति ते विधिलिङ्गलकारस्य स्थाने अर्थेन तेषाम् उपयोगः भवति म्हणजे ज्ञा जानाति तत्र ज्ञा जानाति इति ज्ञानयोग यत् इति प्रत्ययस्य योजनेन तत्र ज्ञातव्यम् इति अर्थः भवति किं ज्ञातव्यं यत् जाण्यास योग्य प्रत्यय महोदय कृत् का कृत्य कृत् इति भिन्नं कृत् प्रत्ययः सर्वे सन्ति 40 140 कृत् प्रत्ययाः सन्ति तर्हि कृत् प्रत्ययेषु कृत्य इति प्रत्ययाः भिन्नाः ते अपि कृत् प्रत्ययाः एव किन्तु तेषां सबसेट् अच्छा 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 यूनिवर्सल सेट अस्ति कृत् सबसेट अस्ति कृत्य सबसेट तर्हि सप्तकृत्य प्रत्ययः पुनरेकवारं वदतु सप्तकृत्य प्रत्ययः कस्मिन् अर्थे विधि निमन्त्रण आमन्त्रणं संभावना एतेन अर्थे वा एतत् करणीयम् इति अर्थे तत् अपेक्षा अस्ति तादृशं ते तस्मिन् अर्थे विधिलिंग अर्थे विधिलिंग अर्थे पण त्याची नावं फक्त सांगा ना तव्यत् अनियर् केलिमर् यत् केलिमर
हा केलिमरिति अस्ति अधिकस्य तस्य उपयोग हा अधिकः न दृश्यते हा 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 प्रत्ययः अस्ति एकः हा अनन्तरं आणि मग यत् क्यप् न्यत् यत् क्यप् यत् न्यत् अत्र यत् इति प्रत्ययः अस्ति पुनः यत् एते सर्वे प्रत्ययाः सर्वेभ्यः धातुभ्यः न भवन्ति तव्यत् अनियर् प्रत्ययः सर्वेभ्यः धातुभ्यः अस्माकं स्वातन्त्र्यमस्ति हा कमपि धातुं स्वीकृत्य वयं तव्यत् अनियर् योजनं कर्तुं शक्नुमः किन्तु यत् क्यप् न्यत् एते प्रत्ययाः विशिष्टेभ्यः धातुभ्यः एव भवन्ति तत्र सूत्राणि सन्ति त्या सूत्र असेल तरच त्याला तो लावू शकतो आता यत् क्यप् न्यत् प्रत्येकम् अन्तिमं तु केवलं य एव अवशिष्यते मग येथे भेदा किमर्थं न्यत् तरी तो नित प्रत्यय होतो तो यत् प्रत्यय सामान्य प्रत्यय होतो किंवा कित कित प्रत्यय होतो मग त्यामुळे ते बदल होतात तरी ज्ञेयम म्हणजे जे जाणण्यास योग्य इन शॉर्ट जाणण्यास योग्य की जाणलं पाहिजे असं काय आहे म्हणजे जे जाणायला पाहिजे ते काय आहे ते जे जाणायला पाहिजे ते आहे एक निमिष हा तरी एषा त्रयः सन्ति ज्ञानं ज्ञेयं महोदय परिज्ञाता महोदय तव्यत आणि अरे प्रत्यय आहेत आणि अव्यय पण आहेत ना ते तव्यत आणि अव्यय पण आहेत ना अव्यय हे कृत्य प्रत्यय अव्यय न भवन्ति नाही पण तव्यत आणि अव्यय आहेत ना न न न तव्य- न तव्यत् अनियर् प्रत्यय प्रत्ययान्त शब्दाः विशेषणं भवति तस्य कर्मपदस्य कर्मणि भवन्ति एते प्रत्ययाः मग त्याला कर्मपदस्य लिंग वचन विकार आहेच ना. लिंग वचन विभक्तीचा विकार आहेत का त्याला हा सर्वम् अस्ति एव सर्वे कृत्यप्रत्ययाः कृत्यप्रत्ययान्त शब्दाः विशेषणानि भवन्ति पुनः कस्य विशेषणानि कर्मपदस्य विशेषणानि भवन्ति अतः तेन पाठः पठितव्यः वा पठनीयः तेन गीता पठनीया क्षम्यतां तरी एतत् सर्वम् अत्र ज्ञा इति धातु जानाति तस्य यत् प्रत्यय इति ज्ञेयम् आता त्रिपुटी असते किम किम ज्ञाता म्हणजे जो जाणतो तो ज्याला जाणलं पाहिजे तो ज्ञेयम ज्ञेयम आणि परिज्ञाता ज्ञानम आणि तस्य ज्ञानम ज्ञानम ज्ञेयम परिज्ञाता येथे श्रोतचं पण आहे श्रोतची पण त्रिपुटी आहे ना श्रोतम हा तद् भिन्नम् अत्र तीन किम् अस्ति हा प्रथमं किं ज्ञाता ज्ञानम ज्ञानम ज्ञेयम आणि परिज्ञाता जो जाणणारा आहे तो आणि जे जाणलं पाहिजे ते आणि त्याचं जाणणं म्हणजे असे जे तीन भाग आहेत आणि हे सगळं एकच आहे ज्ञानम म्हणजे प्रथमम तू ज्ञाता म्हणजे क्षेत्रज्ञ जो जाणला पाहिजे तोही क्षेत्रज्ञ हा आणि त्याचं ज्ञान होणं म्हणजे सुद्धा क्षेत्रज्ञाचं ज्ञान होणं म्हणजे ज्या वेळेला या क्षेत्रज्ञाला समजतं क्षेत्रज्ञाला जेव्हा क्षेत्रज्ञाचं स्वतःचं ज्ञान होतं तेव्हा त्याला ती मिळते क्षेत्रज्ञ जो आहे आत्ता बसलेला तो आवृत्त आहे त्या मायेने आवृत्त आहे अज्ञानाने आवृत्ती आहे त्यामुळे त्याला याचं ज्ञान नाहीये की मीच क्षेत्रज्ञ आहे मीच स्वतः अंश आहे आणि हे प्रकृतीच्या या खेळामध्ये अडकलेलो आहे हे त्याला त्याचं ज्ञान ज्या वेळेला होतं
त्याला आधी पहिल्यांदा कळलं पाहिजे की ज्ञेयम काय आहे. ज्ञेयम मीच आहे, माझंच जाणलं पाहिजे. हे ज्या ज्ञात्याला जेव्हा त्या ज्ञेयांचं ज्ञानम जेव्हा होतं तेव्हा प्रकृते बंधनम गच्छती मोक्षप्राप्ती भवती. तरी ज्ञानम ज्ञेयम परिज्ञाता एते त्रयः सन्ति. तर्हि अत्र प्रथमं ज्ञेयं यत् तत् प्रवक्ष्यामि. किं ज्ञातव्यम् इति प्रथमम् अहं वदामि. ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते. आता इदानीम् एतावत् पर्यन्तं प्रथमं तु क्षेत्रस्य वर्णनं कृतमस्ति. अनन्तरं क्षेत्रस्य यत् ज्ञानं तद् ज्ञानं कथं ज्ञातुं शक्नुमः, तस्य विषये परिवर्तनं कथं भवति इति विषये उक्तमस्ति. इदानीं क्षेत्रज्ञस्य अधिकं वदति. क्षेत्रज्ञस्य विषये इत्युक्ते क्षेत्रज्ञः सः एव तदेव ज्ञेयमस्ति. सः एव ज्ञेयः, तद् ज्ञेयम्. अतः तत् यत् ज्ञेयमस्ति तत् प्रवक्ष्यामि. जे जाणलं पाहिजे त्याच्याविषयी मी तुला आता सांगतो. यत् ज्ञात्वा, ते जाणल्यानंतर अमृतम अश्नुते. अश्नुते इत्युक्ते प्राप्यते. अमृतं प्राप्यते. अनुभव तस्य अनुभवः भवति. अमृतस्य अनुभवः भवति. जे जाणल्यानंतर अमृतानुभवः एव भवति. ज्ञेयं यत् अस्ति तत् इदानीं प्रवक्ष्यामि. यत् ज्ञात्वा अमृतम् अश्नुते. अमृतस्य अनुभवः भवति. कीदृशमस्ति तत्, तस्य वर्णनम् इदानीं करोति. अनादिमत् यस्य न आदि इति अनादि. अनादि योगमतु प्रत्ययः म्हणजे अनादि यस्य व यस्मिन् अस्ति इति, म्हणजे याचा अंत नाही, याचा सुरुवात नाही. अनादिमत म्हणजे ज्याची सुरुवात दिसत नाही, कुठं झालंय ते दिसत नाही. हे जे ज्ञेयम जे आहे त्याच्याबद्दल मी जे तुला आता सांगणार आहे, म्हणजे हे जे ब्रह्मतत्व आहे ज्याचा अंश हा क्षेत्रज्ञ आहे, त्याच्याबद्दल मी आता तुला सांगतो. तो या शरीरात ज्या बंधन आहे त्या शरीराचं वर्णन करून झालं. हे शरीर म्हणजे या पंचमहाभूतांचं आणि त्या प्रकृती अपरा प्रकृतीचं सगळं वर्णन करून झालं. म्हणजे मेडिकल शास्त्रात बोलायचं झालं तर अॅनाटॉमी, फिजिओलॉजी, त्यातलं जे चैतन्य आहे, चेतना म्हणजे तीच फिजिओलॉजी. म्हणजे हार्ट असणं, ब्लड असणं आणि ते ब्लड फिरणं यातला फरक आहे. हार्ट आहे, ब्लड आहे, रक्तवाहिन्या आहेत, हे सगळं झालं संघात. आणि त्यातली चेतना म्हणजे ते रक्त फिरणं, चालू राहणं, रक्ताभिसरण होत राहणं, हे चेतना. असं जे सगळं शरीर आहे हे सगळं पंचमहाभूतांचं अपरा प्रकृतीमधलं सगळं सांगून झालं. ते जाणणारा जो आहे तो क्षेत्रज्ञ, तो याचा अंश आहे पुरुषाचा. त्याच्याबद्दल आता तुला सांगतो. ते तद यद ज्ञेयम असते म्हणजे इत्युक्ते जे जाणलं पाहिजे ते. तद अहं प्रवक्ष्यामि यद ज्ञात्वा अमृतम अश्नुते. कथमस्ति एतत्? अनादिमत अस्ति, परम ब्रह्म. तत् परम अस्ति, तत् ब्रह्मतत्वमस्ति, तत् सत् अपि अस्ति, असत् अपि उच्यते. तेच म्हणजे नेति नेति इति ब्रह्म. आता त्याचं वर्णनच करायचं झालं तर ते असं आहे का नाही, तसं आहे का नाही. त्याला सतही म्हणता येत नाही, त्याला असतही म्हणता येत नाही. असत इत्युक्ते ते माया. ते माया नाहीये, ते सत पण नाहीये. कारण ते त्याला या दोन्ही गोष्टी त्याचं वर्णन म्हणजे दिसलं काय, दिसतंय काय, आहे का असंही नाही आणि नाही का असंही नाही. म्हणजे न सत न असत इति उच्यते. त्याच्या दोन्ही पद्धतीने त्याचं वर्णन करताच येणार नाही. यत् ज्ञातव्यम तत् विस्तरशा कथयामि यत् अवबुद्ध्य मोक्षम अनुभवति. अमृतस्य अमृतम अश्नुते इत्युक्ते मोक्षप्राप्ति. परम ब्रह्म आदिरहितमस्ति. न सत् तद् ब्रह्म विधिमुखेन प्रमाणविषयो न भवति. निषेधमुखेन अपि प्रमाणविषयः न भवति. म्हणजे ते आहे म्हणून पण सांगता येत नाही आणि ते नाही म्हणून पण सांगता येत नाही. प्रमाण त्याचं काही देता येत नाही. प्रमाण म्हणजे त्याचा पुरावा काही देता येत नाही. तादृशम् एतस्य वर्णनम् अस्ति. तर्हि एतस्य वर्णनम् अशक्यमेव अस्ति. अतः नेति नेति इति पद्धत्या एव तस्य वर्णनं शक्यमस्ति.
आता पश्यतु याला त्यामुळे सतही म्हणता येणार नाही, याला असतही म्हणता येत नाही. कारण इथे ते आहे असंही म्हणता येत नाही, ते नाही असंही म्हणता येत नाही. हीच त्याची गंमत आहे. मग आता त्याचं किंचित फंटसी रूपानं जर आपण वर्णन करायचं ठरलं, ते काय वर्णन तर अशक्यच आहे, वर्णन करताच येणार नाही. भगवानला तरी कसं करता येणार. तरी सर्वतः पाणिपादं तत् सर्वतोक्षी क्षीरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति. सर्वतः पाणिपादं, सर्वत्र पाणयः पादाश्च एतेषां समाहारः पाणिपादं. सगळीकडे हातपाय पसरलेले आहेत. हे जस्ट वर्डच आहे असं. सगळीकडे हातपाय पसरलेले. तर सर्वतः अक्षी शिरोमुखम, सगळीकडे त्याची मुख पसरलेलं आहे, सगळीकडं डोळे आहेत. सर्वतः अक्षी शिरोमुखम, सर्व बाजूंना डोळे, डोके आणि मुख आहेत असं. सर्वतः श्रुतिमत, सर्व बाजूंनी कान पण आहे. श्रुतिमत, पुन्हा मतु प्रत्यय. श्रुती यस्य अस्ति व यस्मिन् मतुवर्ते श्रुतिमत, सगळीकडे कान आहेत असा, कान असलेला असा. म्हणजे सगळीकडे कान, सगळीकडे डोळे, सगळीकडे शिर. सर्वतः श्रुतिमत लोके, लोके सर्व आवृत्य तिष्ठती, सर्व व्यापी आहे. थोडक्यात काय सांगायचं की याचं काय वर्णन काय अशक्य आहे, पण असं समजा ना की ज्याचे सगळीकडे पाय आहेत, सगळीकडे हात पसरलेले आहेत, असं काही 1-2 हात 2 पाय वगैरे असं रूप काही त्याचं सांगता येणं अशक्य आहे. सगळीकडेच त्याचे पाय पसरले, सगळीकडेच डोळे, सगळीकडेच मुख, सगळीकडेच कान, असं सगळ्या लोकांना तो सगळ्यांना झाकून उरलेला आहे. सर्वतः पाणिपादं सर्वतः अक्षी शिरोमुखम सर्वतः श्रुतिमत तत् लोके सर्वम आवृत्य तिष्ठती. सर्वत्र आवृत्य सह तिष्ठती. एतस्य वर्णनम्. तस्य ब्रह्मणा सर्वत्र हस्ताः पादाः नेत्राणि शिरांसि मुखानि श्रोत्राणि च सन्ति तत् सकलं जगत् व्याप्य वर्तते. पुनः अग्रे सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयम् दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्. अस्तु, समयः जातः. एतस्य वर्णनस्य कृते अधिकः समयः आवश्यकः, अतः अत्र एव स्थगयामः. तर्हि अत्र एतस्य विषये सर्वं वर्णनमस्ति. एतद्यद् ज्ञेयं क्षेत्रज्ञः तस्य वर्णनम् अत्र कृतमस्ति. तद् अग्रे पश्यामः. अत्र एव स्थगयामः. अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. अस्तु. कदा भविष्यति? धन्यवादः. अग्रे अहं वदिष्यामि. अतः सोमवासरे तु शक्यं न भविष्यति. कः दिनाङ्कः सोमवासरे? 19. अस्ति 29. 29 दिनाङ्के शक्यमस्ति. विंशतितमे दिनाङ्के गन्तव्यमस्ति. 29तमे दिनाङ्के कुर्मः एकं वर्गम्. अनन्तरं पुनः अवकाशः. 13 अध्यायस्य समापनं कुर्मः. 29तमे दिनाङ्के. 29तमे दिनाङ्के. आमाम्. तदा कुर्मः.